नमस्कार। मैं डॉक्टर राजकुमार संस्कृत सौर्यम चैनल में आप सभी विद्वज्जन सभी छात्र छात्राओं का हार्दिक स्वागत करता हूं। यदि आप मेरे चैनल पे पहली बार आए हों तो मेरे चैनल को सब्सक्राइब लाइक कर लें, जिससे संस्कृत के सभी ग्रंथों का पंक्तिशः अध्ययन एवं विशिष्ट व्याख्यान को सुन सकें, श्रवण कर सकें, उसका लाभ उठा सकें। संस्कृत के प्रचार प्रसार के लिए इस वीडियो को आप अधिक से अधिक शेयर करें, जिससे सभी संस्कृत अनुरागियों को इसका लाभ मिल सके। आज के विशिष्ट वक्ता का मैं संस्कृत सौर्यम चैनल में हृदय से हार्दिक स्वागत एवं अभिनंदन करता हूं। आइए हम एक विशिष्ट व्याख्यान की तरफ चलते हैं। धन्यवाद। अखंडमंडलाकारं व्याप्तं येन चराचरं तत्पदं दर्शितं येन तस्मै श्रीगुरुवे नमः। सर्वेभ्यः नमस्काराः। सर्वेभ्यः संस्कृतसप्ताहस्य शुभकामनाः। मया अद्य अकथितं च इति सूत्रम् आश्रित्य कश्चन विचारः भवतां पुरस्तात् प्रस्तोतव्यः। वस्तुतः अकथितं च इति सूत्रस्य उपरि महान् विचारः व्याकरणनिकाये प्रवर्तते, किंच अद्य मया सर्वेषां संस्कृतस्य अपि च व्याकरणस्य सामान्यानां जिज्ञासूनां कृते प्राथमिकरूपेण अत्रत्यानां विचाराणाम् उपस्थापनं करिष्यते। अनन्तरं पश्यामः अन्यस्मिन् व्याख्याने कदाचित् तत्र विस्तरेण अन्ये ये शास्त्रीयाः सन्दर्भाः विषयाः तेपि प्रस्तोष्यन्ते। भवन्तः सर्वेपि जानन्ति अकथितं च इति सूत्रं वैयाकरणसिद्धान्तकौमुद्यां कथं व्याख्यातं। मया यद् दृश्यते, बहवः संस्कृतस्य छात्राः अत्र सम्बद्धाः स्युः, बहवः व्याकरणस्य छात्राः सम्बद्धाः स्युः। अतः प्रथमं मया प्राथमिकः एव विषयः प्रस्तूयते। सिद्धान्तकौमुद्याम् इदं सूत्रं कथं व्याख्यातं, सिद्धान्तकौमुद्याम् अस्य सूत्रस्य कः अर्थः कृतः इति प्रथमम् अस्माभिः विचारणीयम्। तथा हि वैयाकरणसिद्धान्तकौमुद्याम् अपादानादिविशेषैः अविवक्षितं कारकं कर्मसंज्ञं स्यात् इति सूत्रार्थः कृतः। कथम् अयमर्थः कृतः? सूत्रं वर्तते अकथितं च। द्विपदमिदं सूत्रम्। अकथितम् इति प्रथमैकवचनान्तं, च इति अव्ययपदम्। तर्हि कारके इति अनुवर्तते, अधिक्रियते, अपि च कर्म इति पदमपि अनुवर्तते। तर्हि कः अर्थः सम्पन्नः? अकथितं कारकं कर्म इति अस्माभिः अधिकृतं यत्पदम्, अनुवृत्तं च यत्पदं, सूत्रस्थं च यत्पदद्वयम्, अकथितं च कारकं कर्म क्रियापदं योजयामश्चेत् अर्थः भवति अकथितं च कारकं कर्म संज्ञं भवति। तर्हि अत्र एतत् विचारणीयं यत् अकथितशब्दस्य कः अर्थः। अकथितशब्दस्य सामान्य रूपेण अस्माभिः यह लोके अर्थः ज्ञायते
असंकीर्तितः, अकथितः असंकीर्तितः। तर्हि अत्र असंकीर्तितः अर्थः, यः यौगिकः अर्थः, सः अर्थः अस्माभिः अत्र स्वीक्रियते। तर्हि असंकीर्तितं कारकं कर्म भवति इति अर्थः सम्पद्यते। तर्हि अत्र असंकीर्तितं कारकम् इत्यत्र असंकीर्तितम् इत्यस्य कः अर्थः? न कथितः न कथितं कारकं तच्च किम्? अत्र वस्तुतः महाभाष्ये विस्तरेण यद् व्याख्यानं कृतं, याचकारिका प्रदत्ता, तत्र बहूनां व्याख्याने महाभाष्यस्यैव पंक्तीनां व्याख्याने मतभेदाः दृश्यन्ते। कारिकाणां तत्र आगतानां धातूनां विषयेपि मतभेदाः दृश्यन्ते। अकथितशब्दस्य अर्थमीमांसायामपि मतभेदाः दृश्यन्ते। अतः प्रथमं मया तान् मतभेदान् विहाय संस्कृतस्य छात्रेण प्रथमतया यत् ज्ञातव्यं तत् प्रस्तूयते। इदानीं कः अर्थः असंकीर्तित शब्दस्य? कश्च अर्थः तत्र कारिकायाम् आगतानां पदानाम् इति विचारणा अनन्तरं भवति। सामान्यरूपेण भवन्तः जानन्ति, गुरुः बालकं श्लोकं पृच्छति। गोपः गां पयः दोग्धि। गुरुः शिष्यं शास्त्रम् उपदिशति इत्यादिषु अस्माभिः यदा कश्चन छात्रः पृच्छ्यते अत्र गाम् इत्यत्र कर्मसंज्ञा केन सूत्रेण, तदा सः वदति अकथितं च इति सूत्रेण। शिष्यं गुरुः प्रश्नं पृच्छति इत्यत्र शिष्यस्य कर्मसंज्ञा केन सूत्रेण, तदा छात्रः वदति अकथितं च इति सूत्रेण। सूत्रम् इदानीं त्यजामः। केवलं प्रथमम् उदाहरणानि आश्रित्य भाषायां कथं प्रयोगाः भवन्ति इति प्रथमं पश्यामः। अनन्तरं सिद्धान्तकौमुद्यां सूत्रं व्याख्यातं, कथं व्याख्यातं तत्र आगच्छामः। एकं वाक्यं हिंदी भाषया उच्यते चेत्, गाय से दूध दूहता है, गाय का दूध दूहता है, गाय को दूध को दूहता है। गाय को दूध को दूहता है इति हिंदी भाषया अस्माभिः प्रयोगः न क्रियते, किञ्च संस्कृतेन यदा उच्यते अस्माभिः तत्र गां पयः दोग्धि इत्यत्र एतादृशः प्रयोगः भवति। तस्य कः अनुवादः इति उक्ते सति गाय से दूध दूहता है इति तु अनुवादः तस्य साधुः नास्ति। तर्हि गाय को दूध को दूहता है इति वदामः, वस्तुतः तद्वचनं स्वाभाविकं तु न भवति, किञ्च अनुवादनं तदेव भवितुमर्हति। अपि च गाय का दूध दूहता है, तर्हि संस्कृतेन कथं वक्तुं शक्यते? गाय से दूध दूहता है, गाय को दूहता है, गाय का दूध दूहता है। कति वाक्यानि? गाय से दूध दूहता है, अत्र गौः अपादानभूता, गोः अवधित्व विवक्षायाम् अपादान संज्ञा, गाय से दूध दूहता है। गाय का दूध दूहता है इत्यत्र तु कारकं नास्ति। गाय का संबंधः, गाय इत्यस्य संबंधः दुग्धेन सह वर्तते। क्रिया न क्रियते चेत् गाय का दूध दूहता है, अत्र कर्म तु दुग्धमेव भवति। गोः तु केवलं
दुग्धेन सह सम्बन्धः वर्तते, अतः तत्र तु कारकता नास्ति, कारकत्वं नास्ति, अतः गाय का दूध दूहता है। गोः पयः दोग्धि इति गोः इत्यत्र सम्बन्धविवक्षायां सम्बन्धे षष्ठी। इदानीं गां दोग्धि पयः, गाय का दूध, गाय को दूध को दूहता है। तदा गाय को दूध को दूहता है इत्यत्र गौः अकथित रूपेण प्रतिपादिता। कथम अकथित रूपेण प्रतिपादिता? किम अकथित शब्दस्य अर्थः अविवक्षितः इति क्रियते वा, अथवा अन्यः कोऽपि अर्थः? तर्हि भट्टोजिदीक्षितस्य यद् व्याख्यानं तत् अपादानादिविशेषैः अविवक्षितं कारकं कर्म संज्ञं सिद्धांत। आपादानादिविशेषैः अविवक्षितम् इत्युक्ते यदा गोः अपादानरूपेण विवक्षा नास्ति, किन्तु क्रियायाम् अन्वयः वर्तते, तदा इदं सूत्रम्। तर्हि विवक्षा नास्ति, कर्म संज्ञा अस्माभिः विधातव्या, किंच किम अन्यथा भवितुं नार्हति, न सम्भवति। अन्यथापि द्वितीया अत्र भवितुम् अर्हति, तथा हि तुः धातोः अर्थः तर्हि व्यापारानुकूल व्यापारः धात्वर्थः भवति। तदा प्रधान त्यजनानुकूल व्यापार फलं तस्य आश्रयः गौः अपि कर्मता भवत्येव, भवितुम् अर्हति। तर्हि एतत् सर्वं यन्त्राधीनं भवति, मध्ये मध्ये यन्त्रं स्थगितं भवति। तर्हि एकेन प्रकारेण अत्र गोः अपि कर्मसंज्ञा, दुग्धस्यापि कर्मसंज्ञा, पूर्वसूत्र इदानीम् आगतम्। अस्तु, प्रवाहः अवरुद्धः भवति, एतद् इंटरनेट अवरोधकारणात्। अस्तु, तर्हि मया उक्तं भट्टोजिदीक्षितः एवं मनुते यद् गोः कर्मसंज्ञा पूर्वं यत् सूत्रद्वयं वर्तते, कर्तुः ईप्सित्वं कर्म, अपि च तर्हि मया एतत् प्रतिपादितं यत् भट्टोजिदीक्षितस्य मते इदं सूत्रं तावत् वस्तुतः किमर्थम् इति विचारणीयम्। सः एवं मनुते यत् कर्तुरीप्सितमं कर्म अपि च तथा युक्तं चानीप्सितम् इति सूत्रद्वयमेव गां दोग्धि पयः इत्यत्र पर्याप्तम्, अकथितं च इति सूत्रस्य अपेक्षा नास्ति। तर्हि कीदृशी स्थितिः? स एवं कथयति यत् त्याजनं दुहेः अर्थः यदा स्वीक्रियते तदा एवं स्थितिः भवितुम् अर्हति यद् यः मुख्यः व्यापारः
तस्य फलं त्यजनम्। तर्हि एवं कर्तुरीप्सितमं कर्म इति सूत्रेण तथा युक्तं चानीप्सितम् इति सूत्रेण एतत् साधयितुं शक्यते। एतस्य सूत्रस्य का अपेक्षा? तदा सः एवं प्रतिपादयति यत् यदा गोः क्रियायाम् अन्वयेऽपि तस्य शेषत्वेन विवक्षा क्रियते। न माषाणाम् अश्नीयात् इत्यत्र यथा न माषान् अश्नीयात् इत्यस्य वाक्यस्य स्थाने कर्मणः शेषत्वेन विवक्षायां न माषाणाम् अश्नीयात् इति प्रयोगः भवति। तथा अत्र गोः दोग्धिपयः, गोः इत्यत्र षष्ठी न स्यात्, एतदर्थम् इदं सूत्रम् इति भट्टोजीदीक्षितस्य तात्पर्यम्। तर्हि कारकत्वस्य विवक्षायां तु पूर्वसूत्रेण कर्मसंज्ञा सिद्ध्यति, किंच कारकस्यैव शेषत्वेन विवक्षायाम् एतत् सूत्रं षष्ठीं बाधितुं वर्तते इति तात्पर्यं वर्तते भट्टोजीदीक्षितस्य। इति मया इदानीं प्रतिपादितम्, उदाहरणमुखेन प्रतिपादितं, यतोहि अस्माकं छात्राः जानीयुः यत् गोः इत्यत्र षष्ठी पैसा सह सम्बन्धेन भवत्येव, तत्र बाधनं नास्ति। अत्र गोः पयः दोग्धी इत्युक्ते गोसम्बन्धी यत् पयः तद्दोग्धी इति भिन्नं वाक्यं, भिन्नः अर्थः। किंच यदि गोः कारकस्य गोः दोग्धी इति वाक्यं न स्यात्, गोः दोग्धी पयः इत्युक्ते गोः दोहनक्रियायाम् अन्वये अपि तस्य कर्मत्वेन अविवक्षायां सत्यां, यथा माषाणां न अश्नीयाद् इत्यत्र षष्ठी माषाणाम् इत्यत्र शेषत्वेन कर्मणः शेषत्वेन विवक्षायां षष्ठी भवति, तथा अत्र षष्ठी न भवेत्। अतः इदं सूत्रम् इति भट्टोजीदीक्षितस्य तात्पर्यम्। अतः इदं सूत्रं षष्ठीं बध्नाति। अतः अत्र या द्वितीया विभक्तिः तया विभक्त्या शेष अर्थः बोध्यते, न तु कर्मकारकरूपः अर्थः इत्यपि अस्माभिः वक्ष्यते। तर्हि मया उदाहरणम् आरब्धम्। ये संस्कृतजिज्ञासवः सन्ति तेषां कृते प्रथमम् अकथितं च सूत्रस्य वाक्यानि वक्तव्यानि। तर्हि गां दोग्धि पयः, पुनश्च बलिं याचते वसुधां, पुनः तण्डुलान् ओदनं पचति, पुनः गर्गान् शतं दण्डयति। इमानि उदाहरणानि सन्ति। अस्तु, तर्हि प्रथमम् उदाहरणं मया उक्तं, तत्र च भट्टोजीदीक्षितस्य मया मतं प्रतिपादितं यत् इदं सूत्रं कर्मणः शेषत्वविवक्षायां षष्ठीं बाधितुं वर्तते। अतः किम् आगतम्? अतः एतदागतं यत् एतत् सूत्रं न अभविष्यत् चेत् षष्ठी अभविष्यत्, षष्ठी च न स्यात्। न स्यात् इत्युक्ते क्रियायाम् अन्वये सत्यपि षष्ठी न स्यात्। क्रियायाम् अन्वये सति पुनश्च तस्य
कर्मकारकत्वेन अविवक्षायां सत्यां षष्ठी न भवेत्। षष्ठी तु भवति, पैसा सम्बन्धे षष्ठी भवति। अस्तु, इदानीं तत्र भट्टोजीदीक्षितेन अकथितशब्दस्य अर्थः व्याख्यातः एकया कारिकया। सा कारिका वर्तते, सर्वे स्मरन्ति, सर्वे जानन्ति, दुह याच पच दंड रुधि प्रच्छि ची ब्रू शाशु जी मत मुषाम कर्मयुक् स्याद अकथितम तथा स्यान्निह्री कृष्वहाम। तर्हि कः अन्वयः? दुह याच पच दंड रुधि प्रच्छि ची ब्रू शासु जी मथ मुषाम तथा च निह्रीकृष्वहाम कर्मयुक् अकथितम स्यात् इति अन्वयः। अर्थ समझ गए? अन्वय से अर्थ क्लियर हो गया होगा आप सभी को। दुह याच पच दंड रुधि प्रच्छि ची ब्रू शाश जी मथ मुष निह्रीकृष्वः एतेषां धातूनां यत् कर्मयुक् कारकम तत् अकथितम इति। अत्र इदानीं विचारणीयं कर्मयुक्त शब्दस्य कोऽर्थः। तर्हि कर्मणा यद् युज्यते तत् कर्मयुक्। अत्र कर्म इत्युक्ते मुख्यं कर्म, पयः इत्यादीनि कर्माणि। तर्हि मुख्यकर्मणा यद् युज्यते तद् अकथितं, तद् अकथितं, तस्य कर्म संज्ञा भवति चेत् तद् अकथितं कर्म भवति इति। अत्र योगः सम्बन्धः, तर्हि तत्रापि कथं, केन धातुना, कस्य धातोः यद् मुख्यं कर्म तेन कर्मणा कः कदा युज्यते, अत्रापि विचारः वर्तते। तदहम् अग्रे शनैः कारिकायाः व्याख्यानावसरे वदिष्यामि। इदानीं तु प्राथमिकस्तरे सर्वेषां छात्राणां, प्राथमिकछात्राणां बोधाय कर्मयुक् इत्युक्ते कर्मणा सम्बद्धम्, एतावान् अर्थः पर्याप्तः। तर्हि एतेषां धातूनां कर्मणा सम्बद्धं यत् कारकं तदेव अकथितम् इति प्रतिपादितम्। तर्हि दुह याच पच दंड, अत्र एवं विचारणीयं किम अत्र कर्म संज्ञाम् अतिरिच्य अन्यापि कारक संज्ञा सर्वत्र भवितुम् अर्हति न वा? केवलं भाषादृष्ट्या प्रथमं विचारयामश्चेत्, यतोहि अत्र शास्त्रस्य विचारपरम्परायां बहवः छात्राः अपि भ्रान्ताः भवन्ति यत् शिष्यात् गुरुः प्रश्नं पृच्छति इत्यत्र पंचमी भवेत् न वा? अपादान संज्ञा शिष्यस्य स्यात् न वा? एवमेव शिष्यं विनयं याचते इति तु भवत्येव। इदानीं विषयः वर्तते शिष्याद् विनयं याचते इति स्यात् न वा? केचन वदन्ति शिष्याद् विनयं याचते इति प्रयोगः न भवति। महाभाष्ये तथा प्रसंगः समागतः, न हि याचनादेव अपायो भवति। तर्हि अत्र किञ्चित् भाषादृष्ट्या किञ्चित् मया विचारणीयं वक्तव्यम्। अत्र शास्त्रकाराणां मतभेदः दृश्यते। तर्हि भाषाप्रयुक्तृभिः कीदृशः प्रयोगः कर्तुं शक्यः? भाषा तु शास्त्रकारान् पृष्ट्वा न प्रवर्तते,
किंच भाषमाणः यदा यदा शास्त्रं शृणोति तदा सः संदिहानः न भवेत्। संदेहनिवर्तकं शास्त्रं न तु संदेहजनकम्। एकः शास्त्रकारः वदति यत् अपादानविवक्षायाम् अत्र शिष्यात् प्रश्नं पृच्छति इत्यपि भवति, अपि च अपादानत्वस्य अविवक्षायाम् अथवा भिन्नरूपेणापि चर्चा वर्तते। अस्तु, तर्हि अपादानस्य अविवक्षायां कर्मसंज्ञा, तर्हि शिष्यं विनयं, शिष्यं प्रश्नं पृच्छति गुरुः, उभयमपि भवितुमर्हति। अयं विषयः सर्वत्र धातुषु नास्ति, अयं विषयः एतदपि ज्ञातव्यं। दुः धातोः प्रसङ्गे तु स्पष्टरूपेण सर्वेषां मते अपादानसंज्ञापि गोः भवितुमर्हति, अपादानविवक्षापि कर्तुं शक्यते। तर्हि गोः दोग्धि पयः इत्यपि भवत्येव, तत्र कस्यापि विमतिः नास्ति। किंच दुः याच अग्रिमः धातुः याच धातुः वर्तते। तर्हि दुः विषये तु गोः दोग्धि पय मया वाक्यानि उक्तानि सन्ति खलु। अपादानविवक्षायां गाय से दूध दुहता है गोः दोग्धि पयः, पुनः गाय को दूध को दूहता है गाम दोग्धि पयः, पुनः गाय का दूध दूहता है गोः पयः दोग्धि। तर्हि एतत् सर्वं भवति, अत्र कस्यापि विमतिः नास्ति। सूत्रस्य किमर्थं प्रवृत्तिः इति विषये विचारः विवादः भवितुमर्हति, तत् शास्त्रकारेषु विचारः भवतु, प्रवर्ततां। किञ्च भाषाप्रयोक्तृभिः तत्र काचित् विमतिः न दृश्यते, कस्यापि विमतिः नास्ति भाषाप्रयोगदृष्ट्या। किञ्च याच धातोः प्रयोगे किञ्चित् विचारणीयम्। तत्र बलिं याचते वसुधाम् इति उदाहरणं प्रदत्तम्। बलिं याचते वसुधां वामनः। तर्हि अत्र किं बलेः अपादानरूपेण विवक्षा भवितुम् अर्हति वा इति विषयः। इदानीं तु यः अर्थः सः वर्तते, बलि को वसुधा को मांगता है। हिंदी भाषया अस्माभिः तादृशः प्रयोगः न क्रियते, किंच संस्कृते तु बलिं याचते वसुधाम् इति अकथितं च इत्यस्य उदाहरणमेव। अतः एतादृशाः प्रयोगाः, एतादृशानि वाक्यानि संस्कृते तु भवन्ति। अत्र बोधदृष्ट्या विवक्षादृष्ट्या इतोपि विचाराः भविष्यन्ति, कुर्मः, करिष्यामः शनैः शनैः। अत्र मन्ये बहवः विषयाः सन्ति, अत्र व्याख्यानचतुष्टयमपि कर्तुं शक्यते। अतः अहं यथाक्रममेव प्राथमिकस्तरादेव गच्छामि शनैः शनैः। अपि च अत्र महाभाष्यतः आरभ्य इदानीं एस्.डी. जोशी महोदयानां किञ्चित् नूतनं व्याख्यानं वर्तते, तावत्पर्यन्तं यापि शास्त्रपरम्परा तत्र विचारणाम् अहं विधास्यामि। किञ्च अद्य व्याख्याने तावत् सामान्यविषयः एव प्रस्तूयते, यतोहि व्याख्यातॄणां श्रोतॄणां सामान्यः गणः प्रथमं मूलं विषयं जानीयात्। तर्हि अत्र बलेः अपादानसंज्ञा भवितुम् अर्हति वा न वा, भट्टोजीदीक्षितस्य दृष्ट्या अत्र अपादानसंज्ञा प्राप्ता, अपादानविवक्षायां बलेः इत्यपि भवितुमर्हति। बलेः वसुधां याचते। किंच अत्र नागेशभट्टः तथा न स्वीकरोति। सः वदति अत्र तु अपादानसंज्ञा प्राप्ता नास्ति। तर्हि मया किमर्थं किञ्चित् शास्त्रकाराणाम् उल्लेखः क्रियते। इदानीं शास्त्रं तु न पाठ्यते मया, न उच्यते मया, किञ्च शास्त्रकाराणां नामानि किमर्थं स्वीक्रियन्ते, यतोहि अत्र प्रयोगविषये किञ्चित् स्पष्टता भवेत् प्राथमिकस्तरे, यत् शास्त्रकाराः किमर्थम् एवं विचारयन्ति।
अत्र महाभाष्ये उक्तं न हि याचनादेव अपायो भवति तन्मूलम् आश्रित्य श्रीमान् नागेशभट्टः वदति यत् कश्चन यदा कञ्चन याचते तर्हि तस्य याचनया तु केवलम् अपायः न भवति। यदा याचितः सन् सः किञ्चित् ददाति तदा अपायेन युज्यते। अतः अत्र तु आपादानसंज्ञा भवितुं नार्हति। अतः बलेः याचिते वसुधाम् इति न भवति, बलिं याचते वसुधाम् इत्येव भवति। तर्हि येषां मते अपादानविवक्षा कर्तुं शक्यते तेषां कः अभिप्रायः? तर्हि तेषाम् अभिप्रायः वर्तते यः याचकः वर्तते सः यं याचते सः ददाति दास्यति इति बुद्ध्या याचते, अतः बुद्धिकृतम् आपादानम् अत्र वक्तुं शक्यते इति तेषां तात्पर्यम्। अस्तु, अत्र समीक्षा मया न क्रियते, किञ्च एतत्तु वक्तुं शक्यते यत् व्यवहारे उभयविधः प्रयोगः प्राप्यते, दृश्यते। अपि च अस्माभिः अद्य इदानीं संस्कृतसप्ताहसमारोहस्य कश्चन अवसरः सम्पूर्णे राष्ट्रे प्रवर्तते। अतः अद्य मया किञ्चित् भाषादृष्ट्या एव अधिकः विचारः प्रस्तूयते। अतः शास्त्रेण तथा यदि विकल्पाः उद्घाटिताः सन्ति भवन्ति तर्हि तस्यामेव दिशि अस्माभिः गन्तव्यम्। अतः शास्त्रस्य अनुमोदनमपि तस्यां दिशि भवेत् यत् यावन्तः अधिकाधिकाः प्रयोगाः, यावन्ति वाक्यानि अधिकाधिको दृष्ट्या साधूनि शास्त्रकारैः साधयितुं शक्यानि, सः पन्थाः अनुसरणीयः। अतः अपादानविवक्षायां दोषप्रदानापेक्षया तस्य साधने एव अस्माभिः यतनीयम् इति भाषादृष्ट्या औचित्यमावहति। तादृशः प्रयोगः साधुः वर्तते इति एव क्रियते चेत् भाषादृष्ट्या किञ्चित् काचित् समृद्धिः भवति। अस्तु, तर्हि एतावान् सर्वोऽपि विचारः, विचारे च मतभेदाः कथम् आगताः, अयं विषयः आगच्छति। इदानीं मया सामान्यरूपेण विषयः छात्राणां कृते तु बोधितः यत् अकथितं च इति सूत्रम् अकथितस्य कारकस्य कर्मसंज्ञां विधातुं वर्तते। अत्र मतभेदाः स्युः। अकथितं किं भवति इति कारिकया भट्टोजीदीक्षितेन उक्तम्। एतत्तु पाठ्यक्रमे पठने पाठने च सामान्यरूपेण बोध्यते, तन्मया सामान्येन उक्तं। किञ्च अत्र बहवः गभीराः विचाराः सन्ति, तस्यां दिशि अस्माभिः इदानीम् अग्रे गन्तव्यम्। तर्हि गभीराः विचाराः कथम् आगताः? सूत्रकारेण यदि स्वकीया दृष्टिः स्वयं व्याख्याता भविष्यत् तर्हि एवं स्थितिः न भविष्यत्। तर्हि भवन्तः जानन्ति यत् पाणिनेः कः कालः, तत्र विषये विवादः वर्तते। यः कोऽपि सिद्धान्तः भवतु, किञ्च सूत्रकारस्य भाष्यकारस्य च कालविषये कालमध्ये उभयोः कालमध्ये महान् अवकाशः वर्तते। तर्हि भाष्यकारः सूत्रं विवृणोति, तत्र बहुविधं व्याख्यानं सः प्रस्तौति। तत्र बहुविधव्याख्यानानि एव मतभेदस्य कारणानि भवन्ति। तद्व्याख्यानं कः कथं गृह्णाति इत्येव वस्तुतः परस्परं परवर्तिषु मतभेदस्य हेतुः भवति। तर्हि इदानीम् अहं किञ्चित् भाष्यात् प्रारम्भं करोमि,
शास्त्रचर्चायाः इदानीं यावत् मया भाषादृष्ट्या कश्चन पक्षः उपस्थापितः। शास्त्रदृष्ट्या इदानीं कश्चन विचारः आरब्धव्यश्चेत् महाभाष्यं प्रथमतः अस्माभिः द्रष्टव्यं। पुनः भाष्यपङ्क्तिषु कः अभिप्रेतः अर्थः निगूढः सः अर्थः अस्माभिः गृहीतव्यः। तर्हि तस्य अर्थस्य व्याख्यानविषये अथवा व्याख्यानसन्दर्भे वयं टीकां पश्यामः। टीकां पश्यामश्चेत् टीकाकारेषु भेदाः दृश्यन्ते। वस्तुतः भाष्यस्य याः युक्तयः वर्तन्ते तत्रैव विविधाः विमतयः दृश्यन्ते। इदानीं मया किञ्चित् भाष्यस्य अत्र पङ्क्तयः प्रस्तूयन्ते चेत् वरं भवति। अकथितं च इत्यत्र भाष्यकारेण भाष्ये उक्तं केन अकथितम्। केन अकथितम्? अत्र प्रदीपे अयं विषयः विचारितः यत् अकथितशब्दः यौगिकः वर्तते, अप्रधानपरः रूढः नास्ति इत्यत्र केन अकथितम् इति भाष्यं प्रमाणम्। केन इति जिज्ञासा एतादृशे एव सिद्धान्ते स्वीकारे संगच्छते। यतः अकथित शब्दस्य यदि अप्रधान अर्थः स्वीक्रियते, इति रूढः अर्थः स्वीक्रियते चेत् अप्रधानः इति प्रश्नः न सम्भवति। यथा गो शब्दस्य व्युत्पत्तिः गच्छति इति गौः इति भवति, किञ्च गौः इत्युक्ते केन गौः इति प्रश्नः सम्भवति वा? प्रश्नः उदेति वा? न उदेति। यतोहि अत्र क्रिया तावत् केवलं व्युत्पत्त्यर्थमेव उपाधि आज्ञा। तर्हि केन गौः इति न पृच्छ्यते, किञ्च गच्छति केन गच्छति? रथेन गच्छति, उत्तरम् आगच्छति। गन्ता केन गन्ता? रथेन गन्ता, एतद् आगच्छति। तर्हि यत्र क्रिया वस्तुतः प्रवृत्तनिमित्तभूता भवति तत्र एतादृशः प्रश्नः संगच्छते। अतः इदानीम् अहं शास्त्रदृष्ट्या क्रमेण विचारणां कुर्वन् वर्ते। अतः प्रथमं महाभाष्यस्य प्रतिपङ्क्ति मया व्याख्यानं विधीयते। एतस्य व्याख्यानस्य अनुवर्तनम् अग्रेपि भवितुमर्हति। यावत्पर्यन्तम् अद्य भवति तत् कुर्मः। अग्रे च अन्यानि यावन्ति व्याख्यानानि यत्र सम्भवन्ति तदहम् अग्रे सारयिष्यामि। तर्हि अयं विषयः आगतः प्रथमपङ्क्त्या केन अकथितम् इति प्रश्नेन अकथितशब्दः यौगिकः इति प्रतिपादितः। पुनश्च उक्तम् अपादानादिभिः विशेषकथाभिः। तर्हि अत्र किञ्चित् अस्माभिः टीकाकाराः द्रष्टव्याः, वक्तव्याः। यतोहि अस्मादेव स्थानात् मतभेदाः व्याख्याने प्राप्यन्ते। सर्वेपि वदन्ति यदहं भाष्यानुकूलं व्याख्यानं करोमि इति, किञ्च कस्य व्याख्यानं भाष्यानुकूलम् इति तु अध्येतारः एव निर्णयं कुर्युः। अस्तु, तर्हि प्रदीपः अत्र अपादानादिभिः विशेषकथाभिः। प्रश्नः वर्तते केन अकथितम्, उत्तरं वर्तते अपादानादिभिः विशेषकथाभिः। तर्हि प्रदीपोद्योतस्य अत्र वस्तुतः मतभेद प्रस्तुत्यपेक्षया पूर्वम् अहं प्रथमं सम्पूर्णं भाष्यं प्रथमं प्रस्तौमि। केवलं भाष्यस्य मूलस्य अवलोकनेन कीदृशः अर्थः भाष्ये
कारेण अभिप्रेतः भाष्यकारस्य कः अभिप्रायः इति प्रथमम् अस्माकं किमत्र मतमिति प्रथमं वयं पश्यामः। तर्हि मूलं भाष्यं क्रमेण अहं वदामि। तस्य अन्ते भाष्यकारेण किम् अभिप्रेतं स्यात्, मूलेन किम् आगच्छति, तत्रैव भवन्तः श्रुत्वापि स्वयमपि ऊहां कर्तुं शक्नुवन्ति। तर्हि प्रश्नः वर्तते केन कथितम्? उत्तरं वर्तते अपादानादिभिः विशेषकथाभिः। तर्हि अपादानादिभिः विशेषकथाभिः अकथितम्। इदानीम् अत्र विशेषकथाभिः अकथितम्। अत्र अयं प्रश्नः समुदेति यत् कारकत्वेन अकथितं वर्तते न वा, कारकत्वेन असङ्कीर्तितं वर्तते न वा। अत्रैव पुनः मतभेदस्य आरम्भः भविष्यति। तर्हि अनन्तरं तस्मिन् विषये विचारणं कुर्मः। पुनः अग्रे उक्तं किम् उदाहरणम्। तर्हि प्रदीपे अत्र किञ्चित्, यतोहि मूलं भाष्यस्य वक्तुं क्वचित् मतभेदं विनापि मूलं वक्तुं किञ्चित् मया अत्र मध्ये मध्ये प्रस्तुष्यते। मतभेदस्थलस्य व्याख्यानानि अनन्तरं कुर्मः। नटस्य शृणोति इत्यादौ अपि कर्मसंज्ञा प्रसङ्गः इति प्रश्नः। उदाहरणं किमर्थं पृच्छ्यते? तर्हि अत्र कैयटः व्याचष्टे यत् नटस्य शृणोति, भवन्तः जानन्ति यत् आख्यातोपयोगे इति सूत्रं वर्तते खलु। तर्हि नियमपूर्वकविद्यास्वीकारे आख्यातुः तावत् अपादानसंज्ञा भवति। तर्हि वसिष्ठाद् अधीते रामः, यः गुरुः आख्याता वर्तते तस्य अपादानसंज्ञा भवति। किञ्च उपयोगे किं? नटस्य शृणोति गाथाम्। तर्हि नटस्य शृणोति, इदानीं गाथाम् इत्युक्ते सम्बन्धः नटेन सम्बन्धः मया न क्रियते, गाथामपि त्यजन्तु। नटस्य शृणोति, वसिष्ठाद् अधीते, किञ्च नटात् शृणोति इति न भवति, नटात् शृणोति इति न भवति। किं भवति? नटस्य शृणोति। कदा? यदा कश्चन नटात् अध्ययनं न करोति, नियमपूर्वक विद्यां न स्वीकरोति, किञ्चित् केवलं नटस्य यत् कथनं वर्तते तद् केवलं मनोरञ्जनदृष्ट्या सः शृणोति, तर्हि नटात् शृणोति इति न भवति। किं भवति? नटस्य शृणोति। इदानीम् एतद् विचारणीयं, नटस्य इति किं वर्तते? नटस्य इति कारकं वर्तते, यतोहि शृणोति इति क्रियया सह तस्य सम्बन्धः वर्तते। नटस्य कथां शृणोति इति न वदामि अहं। कथामपि वदति चेत् अत्र अस्मिन् प्रसङ्गे नटस्य शृणोति कथाम् इति ज्ञातव्यम्। इत्युक्ते नटस्य सम्बन्धः कथया सह न करणीयः, क्रियया सह एव करणीयः। पुनः कथायाः सम्बन्धोऽपि क्रियया सह करणीयः। तदा अत्र नटः कारकं वर्तते। कारके सत्यपि अत्र नटस्य इति भवति। तर्हि किमर्थं भवति? यतोहि अत्र अपादानसंज्ञा भवितुं नार्हति। तर्हि यदि परिगणनं न क्रियते चेत् तर्हि नटस्य शृणोति इतिवत् गोः दोग्धि इति स्याद् इति तात्पर्यम्। यदि एतत् न एवं नास्ति। यदि परिगणनं न क्रियते चेत् तर्हि नटस्य शृणोति इत्यत्रापि नटं शृणोति इति स्यात्, तदपि अकथितत्वेन गृहीतं स्यात्। अतः अकथितपदेन अत्र के गृहीतव्याः इति वक्तुम् अपेक्षा वर्तते। इमे धातवः ये सन्ति तेषाम् एव यत् कर्मयुक् तद् अकथितं नान्येषां। तर्हि शृणोतेः तत्र परिगणनं नास्ति। अतः नटस्य इत्यत्र अकथितं च इति सूत्रं न प्रवर्तते इति पूर्वं मया यदुक्तं तन्न। तर्हि किमागतं?
यत् परिगणनम् अपेक्षितम् तस्य परिगणनाभावे कः दोषः नटस्य शृणोति इत्यत्रापि नटं शृणोति इति अकथितं चेति सूत्रेण नटस्य कर्मसंज्ञायां सत्यां नटं शृणोति इति आपत्तिः स्यात् तन्न भवेत्। अतः पुनः किं वक्ति प्रदीपकारः अथवा अपादानादिभिः सर्वस्य विषयस्य व्यापनात् उदाहरणात् संभवं मत्वा पृच्छति। मया किमर्थम् एतद् भाष्यस्य उल्लेखः क्रियते पुनः किञ्चित् अवसरे टीकानाम् उल्लेखः क्रियते यतोहि भाष्यं विना अस्माभिः यदि मनोरमा ग्रन्थो वा भवतु शेखरग्रन्थो वा भवतु अन्ये वा ग्रन्थाः स्युः तत्र मतभेदाः वा स्युः तत्र शास्त्रार्थो वा स्यात् भाष्यस्य पंक्तेः अध्ययनं विना तत्सर्वं वस्तुतः सम्यक् न फलति। अतः भाष्यम् अधीतं चेत् सर्वत्र हेतुः ज्ञातुं शक्यते केन हेतुना अयं मतभेदः जायमानः वर्तते अपि च समीक्षापि अनन्तरम् अध्येतृभिः कर्तुं शक्यते यद् किं मतं भाष्यानुकूलं किञ्च भाष्यम् उपेक्ष्य अथवा किंचित तत्र कः अन्यः हेतुः भाषायाः प्रयोगदृष्ट्या कदाचित् केचन व्याख्यातारः भाष्यमपि उपेक्षन्ते। अस्तु तर्हि भाष्यम् आवश्यकम्। इदानीं नटस्य शृणोति इति तु सम्यक् उक्तं किञ्च अग्रे यदुच्यते अथवा अपादानादिभिः सर्वस्य विषयस्य व्यापनात् उदाहरणात् संभवं मत्वा पृच्छति एतत् सम्यक् नास्ति। कथं नास्ति इति अहम् अनन्तरं वदिष्यामि। मया इदानीं भाष्यं मूलं वक्तव्यं। वस्तुतः एतत् सम्यक् नास्ति इति नागेशेनापि उक्तम् अपि च एतद् वदतो व्याघातः वर्तते। पूर्वं नटस्य शृणोति इति उदाहरणं दत्तं यद् अत्र यदि सूत्रं न भवति चेत् एतदस्ति। पुनः वदन्ति अथवा अपादानादिभिः सर्वस्य विषयस्य व्यापनात् तर्हि अपादानादिभिः सर्वस्य विषयस्य व्यापनादिति कथं भवति। नटस्य शृणोति इत्यत्र तु अपादानादिभिः सर्वस्य विषयस्य व्यापनं नास्ति खलु। अतः एतद् कथनं सम्यक् नास्ति अग्रे विचारितं वर्तते। इदानीं मम उद्देश्यं भाष्ये अग्रे आगन्तव्यं। भाष्ये इदानीं यदुक्तं तत् शृण्वन्तु। तर्हि किम् उदाहरणं दुह्याचिरुधि प्रच्छिभिक्षिचियाम् उपयोगो निमित्तमपूर्वविधौ ब्रुविशासि गुणेन च यत् सचते तदतं कविना। एतद् भाष्ये परिगणितं। किं परिगणितं दुहि याचि रुधि प्रच्छि भिक्षि चियाम् उपयोग निमित्तम् अपूर्वविधौ ब्रुविशासि गुणेन च यत् सचते तद अकीर्तितम् आचरितं कविना। कः अत्र अन्वयार्थः कश्च अस्याः कारिकायाः सामान्यः अर्थः। अवश्यम् अस्माभिः शास्त्रजिज्ञासुभिः इयं कारिका ज्ञातव्या। इमां कारिकां विना एतस्य सूत्रस्य विचारः अपूर्णः एव भवति। पुनः अस्याः कारिकायाः क्रमेण अग्रे व्याख्यानं भिन्नमपि अस्ति। पुनश्च किञ्चित् मध्ये मध्ये अत्र कारिकायां ये धातवः न सन्ति तेषाम् अपि योजनं विधाय पुनः केषां योजनं सम्यक् अस्ति केषां नास्ति इति समीक्षां विधाय भट्टोजीदीक्षितेन सा कारिका प्रदत्ता। पुनश्च नागेशभट्टेन तत्रापि प्रतिपत्तिः दर्शिता। अतः कश्चन सूत्रस्य अस्य सूत्रस्य यः व्याख्यानस्य क्रमः वर्तते सः अस्माभिः भाष्यात् आरब्धः वर्तते। तर्हि दुह् याचि रुधि प्रच्छि भिक्षि चियाम् उपयोगनिमित्तम् अपूर्वविधौ। तर्हि उपयोगनिमित्तम् अपूर्वविधौ अकीर्तितम्। दुह् याचि रुधि प्रच्छि भिक्षि चियाम् यद उपयोग निमित्तम तद अपूर्व विधौ अकीर्तितम इति अन्वयः पूर्वार्थस्य। पुनः ब्रुविशासि गुणेन च यत् सचते अपि च ब्रुविशासि गुणेन
च यत् सचते गुणेन बुरुषास्योः यः गुणः यत् गुणभूतं कर्म गुणभूतं कारकं तेन यत् सचते यत् संबध्यते तदपि अकीर्तितम् इति मया अन्वयः उक्तः अर्थः नोक्तः अन्वयः उक्तः इदानीम् अर्थः सामान्यरूपेण करणीयः तर्हि उपयोगनिमित्तम् अत्र तु धातूनां परिगणनं पूर्वं यद् वर्तते तत्र किम् अस्माभिः किं पदं प्रथमं विवरणीयम् अत्र विवरणयोग्यं पदं वर्तते उपयोगनिमित्तम् अपूर्वविधौ इति पदद्वयं पूर्वार्थे तर्हि उपयोगशब्दस्य को अर्थः तर्हि उपयोगशब्दस्य अर्थः उपयुज्यते असौ उपयोगः इत्युक्ते प्रधानं कर्म पयः इत्यादि तस्य निमित्तं कारणं तर्हि मुख्यकर्मणः यत् कारणं निमित्तं तदेव अकथितं केषां धातूनां दुहि याचि रुधि प्रक्षि भिक्षि चियाम् तर्हि एतेषां धातूनां यद्भवति यः भवति उपयोगः इत्युक्ते मुख्यं कर्म उपयोगः इत्युक्ते कर्म तस्य यद्भवति निमित्तम् अपूर्वविधौ तद् अकथितम् उच्यते इदानीम् आगतम् तर्हि उपयोगनिमित्तम् इत्यस्य अर्थः अस्माभिः उक्तः अपूर्वविधौ इत्यत्रापि मतभेदाः सन्ति पूर्वविधिविषयाभावे इति अर्थः तु शब्देन आगच्छति एव अस्मात् सूत्रात् पूर्ववर्तीनि यानि सूत्राणि तेषां विधिविषयाभावे किञ्च केचन अत्र पूर्वपदस्य अपूर्वविधौ इत्यत्र परविधौ अपि पूर्वपदेन तावत् अन्यविधिविषयाभावे इत्यर्थः क्रियते तर्हि पूर्वपदस्य अन्यः अर्थः स्वीक्रियते अपूर्वविधौ इत्युक्ते अन्यविधिविषयाभावे इत्यर्थः स्वीक्रियते तस्य सार्थक्यं वस्तुतः नास्ति इति नागेशः प्रतिपादयति एतत् सर्वमहम् अनन्तरं वदिष्यामि किञ्च अपूर्वविधौ यत् सूत्रे उक्तम् अत्र कारिकायाम् उक्तं तस्य सामान्यः अर्थः मया उक्तः पूर्वविधिविषयाभावे तर्हि अत्रापि पुनः इदानीं किमर्थमहम् एतत् सर्वं मध्ये मध्ये मतभेदं केवलं दर्शयन् अस्मि यतोहि अत्र सर्वत्र औचित्यं वा अनौचित्यं वा एतत् सर्वं क्रमेण विचारणीयं भवति तर्हि कुत्र कुत्र भाष्यपङ्क्तिषु मतभेदाः व्याख्याने सन्ति तत्र अनन्तरं विचारयामः किञ्च भाष्यं किं वक्ति प्रथमं पश्यामः भाष्यकारस्तु अपूर्वविधौ इत्येव वदन्ति अत्र मया उक्तम् अपूर्वविधौ इत्यस्य पूर्वशब्दस्य अन्यः अर्थः अपि कृतः कैश्चित् तत्सर्वम् अस्माभिः विचारयिष्यते पुनः यः अर्थः पूर्वविधिविषयाभावे क्रियते चेत् तर्हि पूर्वविधिशब्देन को अर्थः हि प्रेतः एतत् सूत्रापेक्षया पूर्वसूत्राणां विधिविषयो वा अथवा अत्र या कर्मसंज्ञा इत्युक्ते एतेन भवतु वा पूर्वेण भवतु वा अथवा अन्याः संज्ञाः तर्हि कर्मसंज्ञायाम् अस्य सूत्रस्य पूर्वसूत्रस्य भेदं विहाय व्याख्यानं वा अथवा एतत् सूत्रद्वयस्यापि भेदं स्वीकृत्य व्याख्यानं वा इत्यादयोपि विचाराः सन्ति अहं क्रमेण तत्र आगमिष्यामि सर्वेपि विषयाः अग्रे वक्ष्यन्ते किञ्च भाष्ये किमस्ति भाष्यस्य मूलं किं वक्ति इति इदानीं मया कारिकायां पूर्वार्धः व्याख्यातः दुहि याचि रुधि प्रक्षि भिक्षिचियाम् उपयोगनिमित्तम् अपूर्वविधौ पुनः इदानीं प्रश्नः वर्तते यत् कथम् उपयोगनिमित्तता गोः वर्तते तर्हि दुह याच रुधि प्रक्षि भिक्षिचियां धातूनां यद्भवति मुख्यं कर्म तस्य निमित्तं तावत् तस्य मुख्यकर्मणः निमित्तं तावत् भवति गौ
यतोहि अस्माभिः यद् दुग्धं प्राप्यते तस्य कारणं भवति गौ। तर्हि एवमेव अन्यत्रापि अस्माभिः भिन्नभिन्नरूपेण व्याख्यानम् अपेक्षितं भवति। कथं यास् धातोः यद् मुख्यं कर्म तस्य निमित्तता बलौ कथं वर्तते, एवमेव सर्वेषां धातूनाम् उपयोगनिमित्तता कथम् इति व्याख्यानम् अपेक्षितं। किञ्च एतत् सर्वं तु तावत् यद् मुख्यं कर्म ततः इदानीं मुख्यकर्मणः प्राप्तेः यः उपायः अस्माभिः व्यापारः क्रियते, कर्मणि यत् फलं तस्य जनकात् व्यापारात् पूर्वमेव एते मुख्यकर्मणा सह सम्बद्धाः भवन्ति। अत्र एतेषां धातूनां यद् निमित्तं वर्तते तन्निमित्तम् एतेषां धातूनां यद् मुख्यं कर्म तत्र व्यापारात् प्रागेव सम्बद्धता वर्तते। किञ्च पुत्रं धर्मं ब्रूते, अत्र तु पुत्रं धर्मं ब्रूते अथवा शिष्यं धर्मं ब्रूते, पुत्रं धर्मं शास्ति इत्यत्र वस्तुतः यः व्यापारः वर्तते, शासनव्यापारः, कथनव्यापारः, ततः परं मुख्यकर्मणा सह पुत्रस्य सम्बन्धः भवति। अतः पूर्वं किमुक्तम् अत्र किमुक्तम्, अत्र भेदः कृतः। पूर्वं तु उपयोगनिमित्तम् उक्तम्, अत्र च उक्तं ब्रुविशासि गुणेन च यत् सचते। अतः अत्र सम्बन्धश्च व्यापारात् परं भवति इति। अस्याः कारिकायाः अपि विस्तरेण व्याख्यानं वर्तते। कारिकायाः व्याख्यानसमये एव बहवः मतभेदाः आगमिष्यन्ति, किञ्च मया मूलम् इदानीं प्रथमं केवलं मूलमात्रम् अन्वयमात्रं प्रस्तूयते। भवतामपि किञ्चित् चिन्तनम् अस्यां दिशि, व्याख्याकर्तॄणां चिन्तनं विना कथं मूलं दृष्ट्वा भवति इति तदर्थं क्रियते। पुनश्च अत्र भाष्ये उक्तं दुहि गां दोग्धि पयः, पुनः तस्य बाधनं कृतं नैतदस्ति कथिता अत्र पूर्वापादानसंज्ञा। अतः उदाहरणं दत्तं गां दोग्धि पयः, तस्य च खण्डनं कृतं कथिता अत्र पूर्वापादानसंज्ञा। तर्हि एतद् अकथितं न भवति। तर्हि यतोहि अपूर्वविधौ उक्तं खलु, तर्हि अत्र पूर्वविधिः प्राप्तः वर्तते। तर्हि पूर्वविधिविषयाभावे अकथितं भवति। अत्र तु पूर्वविधिविषयः वर्तते। पूर्वविधिः अत्र अपादानविधिः वर्तते, तर्हि पूर्वविधिविषयाभावः नास्ति। तर्हि एतत् मनसि निधाय एतद् अकथितं नास्ति इति अत्र भाष्ये उक्तं। पुनः याचि इदं तर्हि पौर्वं गां याचते इति। पुनः अस्यापि खण्डनं कृतं नैतदस्ति कथिता अत्र पूर्वापादानसंज्ञा। अत्र खण्डनं विधाय पुनः खण्डनस्य खण्डनं करोति। अतः पूर्वं यदुदाहरणं दत्तं पौर्वं गां याचते, तस्य मण्डनदृष्ट्या वदति भाष्यकारः न याचनादेव अपायो भवति, याचितोऽसौ यदि ददाति ततो अपायेन युज्यते। पूर्वं यत् खण्डनं कृतम् अत्र अवधेयम् अस्माभिः। पूर्वं यत् खण्डनं कृतं गां दोग्धिपयः इत्यत्र अत्र उदाहरणं भवितुं नार्हति, यतोहि अत्र पूर्वविधिविषयः वर्तते कथिता अत्र पूर्वापादानसंज्ञा। अस्य खण्डनस्य पुनः खण्डनं न कृतम्, अतः उदाहरणं खण्डितमेव स्थापितं तत्र। किञ्च अत्र पौर्वं गां याचते इति उक्त्वा अत्र उदाहरणखण्डनाय यद्भाष्यमुक्तं कथिता अत्र पूर्वापादानसंज्ञा, तस्य पुनः खण्डनं विहितं न। अत्र पूर्वापादानसंज्ञा न कथिता। कथं न कथिता? अतः अत्र पूर्वविधिविषयाभावः अत्र साध्यते, न हि याचनादेव अपायो भवति। याचितोऽसौ यदि ददाति ततो अपायेन युज्यते
एतत् सर्वम् एतदर्थं ज्ञातव्यं यतोहि एताभ्यः भाष्यपङ्क्तिभ्यः एव परम् अस्माभिः मतभेदानाम् अवकाशः आगच्छति। तर्हि पूर्णं भाष्यं मूलं भाष्यमत्र इदानीं प्रस्तुतव्यम्। अस्तु, तर्हि अस्मिन् उदाहरणे किं जातम्? एतद् उदाहरणं तावत् भाष्यकारदृष्ट्या अस्य उदाहरणं भवितुम् अर्हति। किञ्च गामदोग्धिपयः इति उदाहरणम् इदानीन्तनभाष्यदृष्ट्या भवितुं नार्हति। यतोहि पूर्वविधिविषयः तत्र वर्तते, पूर्वविधिविषयः भावः नास्ति गामदोग्धिपयः इत्यत्र। पुनः रुधि धातोः उदाहरणे उक्तम् अनु अवरुणद्धि गां व्रजम्, अन्वरुणद्धि गां व्रजम्। नैतदस्ति कथितात्र पूर्वाधिकरणसंज्ञा। अत्र उदाहरणस्य खण्डनं विहितं। खण्डनं विधाय पुनः तस्य खण्डनस्य खण्डनं न कृतं, पुनः अग्रे गतं। तच्छि माणकं पन्थानं पृच्छति। पुनः खण्डनं कृतं, नैतदस्ति कथितात्र पूर्वापादानसंज्ञा। पुनः खण्डनस्य खण्डनं क्रियते, न अत्र अपादानसंज्ञा न प्राप्नोति। कथं? नैतदस्ति कथितात्र पूर्वापादानसंज्ञा इत्यस्मात् परम् उच्यते न प्रश्नादेव अपायो भवति। कश्चन कञ्चन पृच्छति चेत् प्रश्ने कृते एव अपायः न सम्भवति। यदा सः पृष्टः सन् उत्तरं ददाति तदा एव अपायः भवितुमर्हति। अपायः कथञ्चित् प्रतिपादयितुं शक्यते। पृष्टोऽसौ यदा आचष्टे ततो अपायेन युज्यते। तर्हि एतद् उदाहरणम् इदानीं स्थापितम्। इत्युक्ते एतदपि उदाहरणं सम्भवति। अत्र पूर्वविधिविषयाभावः वर्तते। पुनः भिक्ष इत्यस्य उदाहरणं दीयते, पौर्वं गां भिक्षते। अत्र एतदपि मनसि अवधेयमस्माभिः। भाष्ये याच धातुः अपि दत्तः, पुनः भिक्ष अपि दत्तः, भिक्ष धातुः अपि दत्तः। ततः अत्र किमर्थम् एतद् अस्ति? किम् अत्र अर्थनिबन्धनासंज्ञा वा अथवा परिगणने ये धातवः ते एव? अत्र एतत् सर्वं भाष्ये अस्माभिः यदि इदानीम् अवधीयते चेत् अनन्तरं विचारणायां सौकर्यं भविष्यति। तर्हि भाष्यं स्मर्य पुनः अस्यापि खण्डनं कृतं। भिक्षि पौर्वं गां भिक्षते। नैतदस्ति कथितात्र पूर्वापादानसंज्ञा। किञ्च एतस्य खण्डनस्य पुनः खण्डनं क्रियते, न भिक्षणादेव अपायो भवति, भिक्षितोऽसौ यदि ददाति ततो अपायेन युज्यते। अतः इदम् उदाहरणं सम्भवति इति तात्पर्यं। पुनः क्षीयं वृक्षम् अवचिनोति फलानि। नैतदस्ति कथितात्र पूर्वापादानसंज्ञा। इदानीम् अस्य खण्डनस्य खण्डनं न कृतम्। इत्युक्ते एतत् खण्डितम् उदाहरणम् इदानीन्तनभाष्यदृष्ट्या। तर्हि किम् आगतम्? तर्हि इदानीम् आगतं यत् इदानीं यावत् दुह याच पच दण्ड रुधि प्रच्छि किं न दुह याचि रुधि प्रच्छि भिक्षिचीयाम् एतावत्पर्यन्तं त्रयः एव धातवः आगताः यत्र उदाहरणसङ्गतिः दर्शयितुं शक्यते। अन्यत्र खण्डनं विहितं। पुनः अग्रे उच्यते ब्रुविशासि गुणेन च यत् सचते तदकीर्तितमाचरितं कविना। ब्रुविशासि गुणेन यत् सचते, अत्र गुणशब्दस्य अर्थः वर्तते। वस्तुतः अस्माभिः अत्र गुणशब्देन प्रधानं कर्म एव स्वीक्रियते। तर्हि गुणशब्दः किमर्थं प्रयुज्यते चेत् तर्हि व्यापाररूपापेक्षया फलम् अप्रधानं भवति। यतः साधनं फलाश्रयभूतं यत् कारकं कर्मकारकं तदपि व्यापारं प्रति अप्रधानमेव भवति। अतः गुणशब्दस्य प्रयोगः वर्तते इति व्याख्याकाराः वदन्ति। अस्तु, अपि च अत्र गुणशब्देन प्रधानं कर्म स्वीक्रियते इति परम्परायां विमतिः नास्ति। तर्हि ब्रुविशासि गुणेन यत् सचते सम्बध्यते युज्यते तच्च उदाहरणम्। किं पुनस्तत् पुत्रं ब्रूते धर्मं पुत्रम् अनुशास्ति धर्मम् इति। अत्रापि उच्यते नैतदस्ति कथितात्र पूर्वा संप्रदान संज्ञा। तर्हि एतदपि खण्डितं।
तर्हि त्रीणि एव उदाहरणानि आगतानि। कानि कानि? इदानीन्तनभाष्यं यावत् त्रीणि उदाहरणानि अस्य सूत्रस्य सिद्धानि। तर्हि एतावत्पर्यन्तं भाष्यं दृष्ट्वा किं ज्ञायते? अकथितशब्दस्य अर्थः भवति पूर्वं केनापि सूत्रेण यस्य काचित् संज्ञा न कथिता अपूर्वविधौ, तर्हि यस्य इत्युक्ते अविवक्षा इति विषयः न, अपि तु अयमर्थः उक्तः इदानीं यावत् यत् पूर्वसूत्रेण यस्य कारकस्य काचिदपि संज्ञा न उक्ता न कथिता तदेव अकथितं च इत्यस्य उदाहरणं भवति। तद्दृष्ट्या तावत् इदानीं मया सिद्धान्तः नोच्यते, इदानीम् एतावत् पर्यन्तं यद् भाष्यं तावत्पर्यन्तम् एतद् आगतं। तर्हि त्रीणि एव उदाहरणानि। कानि कानि? तर्हि याच, पुनः भिक्ष, पुनः प्रच्छि, एतेषां धातूनां, त्रयाणां धातूनाम् एव इदानीं यावत् अस्य सूत्रस्य उदाहरणत्वेन परिगणनं कर्तुं शक्यते। तस्मात् त्रीणि एव उदाहरणानि। पौर्वं गां याचते, माळवकं पन्थानं पृच्छति, पौर्वं गां भिक्षते। त्रीणि उदाहरणानि इत्युक्ते त्रीणि उदाहरणानि न, त्रयः एव धातवः यत्र उदाहरणानि वक्तुं शक्यन्ते। उदाहरणानि तु कोटिशः भवन्तु, किञ्च त्रयः एव धातवः, त्रयाणामेव धातूनाम् उदाहरणानि सम्भवन्ति। इदानीम् अयं विषयः अत्र त्यक्तः। अग्रे किमपि यद् आरब्धं तद् एतेन सम्बद्धम् इति व्याख्याकाराः वदन्ति। यद् त्रीणि उदाहरणानि वा अथवा सर्वाणि उदाहरणानि वा अस्य निर्णयः इदानीं त्रयाणाम् उदाहरणत्वमस्ति इति एकः वादी वर्तते, सर्वेषामपि उदाहरणत्वं सम्भवति इति एकः वादी वर्तते। अतः कः सिद्धान्तः पक्षः एतद् निर्णेतुम् अग्रिमं भाष्यं वर्तते इति व्याख्याकाराः वदन्ति। तद् वयं व्याख्यानानि दृष्ट्वा पश्यामः कि भाष्यं किं वक्ति इति पश्यन्तु। अथ ये धातूनां द्विकर्मकाः तेषां किं कथिते लादयो भवन्ति आहोस्वित् अकथिते। इदानीम् अहं व्याख्यानं विहाय मूलं भाष्यं प्रस्तौमि, यतोहि कदाचित् किं भवति, व्याख्यानं दृष्ट्वा व्याख्याकारस्य सिद्धान्तः अस्माकं बुद्धौ प्रभावं जनयति। अतः प्रथमं भवन्तोपि व्याख्यां विना किञ्चित् विचार्यन्तु भाष्यकारस्य कः अभिप्रायः। तर्हि अत्र प्रश्नः वर्तते, अथ ये धातूनां द्विकर्मकाः तेषां किं कथिते लादयो भवन्ति आहोस्वित् अकथिते। भवन्तः जानन्ति यद् कर्मणि लकारे कृते कर्म उक्तं भवति, तर्हि उक्ते कर्मणि प्रथमा भविष्यति। तर्हि अत्र प्रश्नः वर्तते, अत्र यदि ये द्विकर्मकाः धातवः किं कथिते लकारे कथिते लादयो भवन्ति आहोस्वित् अकथिते। इदानीम् एकम् उदाहरणं स्वीकरोमि। अत्र गां बलिं याचते वसुधां। गामिति त्यजन्तु, इदानीम् अग्रे तदपि आगतं, तदपि अहं वदिष्यामि। किञ्च इदानीं निर्विवादम् उदाहरणमेकं स्वीकुर्वन्तु। बलिं याचते वसुधाम्। अत्र लकारः, अत्र कर्मद्वयं वर्तते। लकारः क्रियते चेत् एकं कर्म उक्तं भवति। तर्हि किं कर्म उक्तं भवति अयं प्रश्नः। तर्हि तस्य उत्तरं दत्तं कथिते लादयः इत्युक्ते, कथिते इत्युक्ते यत् एतेन सूत्रेण कर्मसंज्ञकं वर्तते तन्न, अपि तु यत् प्रधानं कर्म वर्तते तत्र लकारः, तस्मिन् कर्मणि लकारः। इदं भाष्यं तदेव वक्ति। कथिते लादिभिः अभिहिते। तर्हि अयं प्रश्नः गुणकर्मणि का कर्तव्या। अत्र यदि कथिते लकारः तर्हि गुणकर्मणि इत्युक्ते अत्र गुणकर्मपदेन अकथितकर्म। तर्हि कथिते लकारश्चेत् कथिते कर्मणि लकारः, तर्हि कथितं कर्म किं भवति। कथितं कर्म बलिं याचते वसुधाम् इत्यत्र वसुधा कथितं कर्म, कर्तुरीप्सिततमं कर्म
इति सूत्रेण कथितं कर्म। तर्हि गुणकर्म अत्र किं भवति, गौणं कर्म किं भवति, अकथितं कर्म किं भवति, तर्हि बलिः भवति। तर्हि वसुधा याच्यते, तर्हि बलि इत्यत्र का विभक्तिः। वसुधा इति प्रधानं कर्म, प्रधाने कर्मणि युक्ते वसुधा याच्यते इति क्रियते चेत् तर्हि गौणे कर्मणि का विभक्तिः इति प्रश्नः। तर्हि कथिते लादयश्चेत् स्युः षष्ठीं कुर्यात् तदा गुणे। यदि लादयः कथिते भवन्ति तर्हि गुणे गुणकर्मणि षष्ठी कुर्यात्। इत्युक्ते कथिते लादयश्चेत् स्युः षष्ठी गुणकर्मणि तदा कर्तव्या। दुह्यते गोः पयः याच्यते पौर्वस्य कम्बलः। पश्यन्तु, इदानीं यावत् पूर्वं भाष्ये मया भाष्यस्य अतएव तत्र उपस्थापनं क्रियते यत् इदानीं यावत् पूर्वं भाष्ये किमुक्तं यत् त्रीणि एव उदाहरणानि। इदानीं किमुच्यते, कथिते लादयश्चेत् स्युः षष्ठीं कुर्यात् तदा गुणे। कथिते लादयश्चेत् स्युः षष्ठी गुणकर्मणि तदा कर्तव्या। गुणकर्मणि षष्ठी कर्तव्या। अत्र कर्मणि प्रयोगे गौः गुणकर्मपदेन उच्यते। एतद् गुणकर्म गौणं कर्म। पूर्वमुक्तं त्रीणि एव कर्माणि। इदानीं कर्मणि प्रयोगे एतद् गौणं कर्म स्वीकृतम्। अतः व्याख्याकाराः किं वदन्ति अत्र, एतद् एते वादिनः सन्ति, एते प्रतिवादिनः सन्ति, अतः अमुं सिद्धान्तं स्थापयितुम् एतादृशः विचारः क्रियते। किञ्च पूर्णं भाष्यम् अत्र प्रस्तूय भाष्यस्य परस्परं पौर्वापर्यं च दृष्ट्वा कः अर्थः भाष्यकारेण अभिप्रेतः इति अस्माभिः मूलेन प्रथमं निर्धारणीयः, विचारणीयः। अनन्तरं व्याख्याकारेषु मतभेदानाम् अवसरः कथम् आगतः एतद् विचारणीयं। पुनश्च मतभेदेषु सत्सु किं मतम् अस्माभिः सिद्धान्तरूपेण स्थापयितुं शक्यते एतद् विचारणीयं। पुनश्च अत्र केचन नूतनाः विचाराः अपि सन्ति एस्.डी. जोशी महोदयानां, तेपि विचारणीयाः। पुनश्च सर्वेषां समीक्षा करणीया। तर्हि प्रथमं भाष्यं पूर्णरूपेण अस्माभिः आलोडनीयम्। अत्र अस्मिन् प्रसङ्गेपि विचारणा करणीया। अस्तु, तर्हि किम् आगतं? पूर्वमुक्तं त्रीणि उदाहरणानि। इदानीम् उच्यते कथिते लादयश्चेत् स्युः षष्ठीं कुर्यात् तदा गुणे। तर्हि किमुक्तं? दुह्यते गोः पयः याच्यते पौर्वस्य कम्बलः। तर्हि दुह्यते गोः पयः। गोः पयः इत्युक्ते अत्र गोसम्बन्धिपयः अर्थः नास्ति। पयसा सह गोः सम्बन्धः न प्रदर्श्यते, अपि तु गुणकर्मणि इत्युक्ते इदानीम् एतद् गौणं कर्म तत्र षष्ठी भवति इति उच्यते। एवमेव तर्हि दुह्यते गोः पयः इत्यत्र गो इत्यत्र षष्ठी दत्ता। याच्यते पौर्वस्य कम्बलः इत्यत्र पौर्वस्य इत्यत्र षष्ठी दत्ता। अत्र भाष्यकारः उभयमपि कर्मत्वेन स्वीकरोति, किञ्च प्रधाने कर्मणि यदा लकारः प्रतिपादितः तथा गौणे कर्मणि सः द्वितीयां न प्रतिपादयति, षष्ठीं प्रतिपादयति। उत्तरमस्ति कथं? तर्हि उक्तम् अकारकं हि अकथितात्। अकारकं हि अकथितात्। एतत् कारकं न भवति यतोहि एतत् अकथितम्। तर्हि किम् आगतम्?
इदानीम् आगतम् एतद् वस्तुतः अकथितत्वात् अकारकं वर्तते, अतः अकारकत्वात् अत्र षष्ठी विधेया। किं तात्पर्यं भाष्यकारस्य? वस्तुतः अत्र व्याख्याकाराणामेव व्याख्यानम् अस्माकं कृते सहायकं भवति, किञ्च प्रथमं मूलमेव एकवारं व्याख्यां विना पठामः। कारकं चेत् तु न कथा। यदि एतत् कारकम् अभविष्यत् चेत् अकथितं कथम् अभविष्यत्? अतः इदानीम् अयं विषयः अत्र त्यक्तः, यद् कारकं हि अकथितात्, अकारकं हि अकथितात्, एतत् अकारकं भवति, यतोहि एतत् अकथितम् अस्ति। तर्हि अत्र किं भाष्यकारेण स्वीक्रियते? यत् एतत् कारकं नास्ति, यतोहि एतत् कारक केनचित् रूप यद् अपादानादि विशेष कारक रूपेण कथितं नास्ति। अत्रैव पुनः विवादस्य अवसरः आगच्छति, यद् अपादान विशेष रूपेण अकथितं चेत् किं कारकत्व सामान्य रूपेण कारकं भवितुं अर्हति वा इत्यादयः। अस्तु, भाष्यमूले अग्रे गच्छामः। इदानीं भवन्तः एवं चिन्तयेयुः, यद् कश्चन कः निष्कर्षः भाष्यस्य निष्कर्षः वस्तुतः भवद्भिः अस्माभिः पूर्णम् अत्र प्रसङ्गे भाष्यं दृष्ट्वा प्राप्तव्यः। तत्र टीकाकाराणामपि पक्षः प्रस्तुतव्यः। अग्रे उच्यते, अथ कारके सति का कर्तव्या? कारकं चेत् विजानीयात् यां यां मन्येत सा भवेत्। कारकं चेत् विजानीयात् या या प्राप्नोति सा सा कर्तव्या। दुह्यते गोः पयः, याच्यते पौरवात् कम्बलः। तर्हि एवं अत्र एतेषां कारकत्व स्वीकारे का विभक्तिः करणीया इत्युक्ते कारकविशेष रूपेण गवादीनां स्वीकृतौ का विभक्तिः? तर्हि या विभक्तिः प्राप्नोति सा भवतु। एतत् उक्त्वा अत्र किम् आगतं? सिद्धान्तस्तु वस्तुतः वयं जानीमः यद् व्याकरणशास्त्रे गौडे कर्मणि दुह्यादे प्रधाने निहि कृष्महाम् इत्यादयः सिद्धान्ताः सन्ति। किञ्च तद् अनन्तरं वयं विचारयामः। इदानीं भाष्ययुक्तं तदेव मया प्रस्तूयते। सर्वं भाष्यमुक्त्वा कः निष्कर्षः कथं प्राप्तव्यः, केन कस्मात् भाष्यात् किम् आगच्छति, कः कम् अर्थं स्वीकृतवान्, एतत् सर्वं विचारयिष्यते। इदानीम् उच्यते, कथिते यः कर्मणि लकारः उक्तः सः वस्तुतः अन्यस्य सिद्धान्तः वर्तते। अत्र तु वस्तुतः सिद्धान्तः अयं न स्वीकर्तुं शक्यते अस्माभिः। तर्हि अत्र उक्तं कथिते अभिहिते त्वविधिः। त्वविधि इत्यस्य अर्थः, त्वशब्दस्य अर्थः अन्यः, अन्यस्य विधिः इत्यर्थः। अन्यस्मिन्नेव अर्थे तव विधिः इति व्याख्यानं कृतं वर्तते अग्रे। युष्मदर्थोऽपि अन्यरूपेण अत्र विवक्षितः वर्तते अग्रे व्याख्याने। तर्हि किं भाष्यम् अत्र? कथिते अभिहिते त्वविधिः त्वमतिः गुणकर्मणि लादिविधिः सपरे। सपरे सह परेण योगेन इत्युक्ते गतिबुद्धिप्रत्यवसानार्थ इति सूत्रस्य योगेन गुणकर्मणि एव लकारः भवति, न तु कथिते प्रधाने कर्मणि अपितु गौडे कर्मणि इति भाष्यस्य तात्पर्यम्। इत्येव अस्माभिः पाठ्यते। किञ्च एतत् सर्वं वस्तुतः केवलं शास्त्रदृष्ट्या न। अहम् अनन्तरं यदा अस्य सूत्रस्य विचारणायाम् अग्रे विचारं विधास्यामि
तदा शास्त्रे यावान् विचारः वर्तते सः अनुभवमूलः विचारः वर्तते। शास्त्रकारैः केचन विषयाः अत्र शास्त्रदृष्ट्या उक्ताः, केचन अस्माकं दैनन्दिनजीवने यः अस्माकं बोधः भवति तद्दृष्ट्या इतोपि विचारणीयाः। तस्य मूलं भाष्ये अपि च मतान्तरेषु लब्धम् अस्ति। अतः अहम् अग्रे यदा किञ्चित् इतोपि वक्ष्यामि, शास्त्रदृष्टिम् आश्रित्य आधुनिकभाषाविज्ञानदृष्ट्या अथवा आधुनिक अर्थविज्ञानदृष्ट्या यदा काचित् विचारणा भविष्यति तदा एतत् सर्वं भाष्यं तत्र उपयोगाय कल्पिष्यते, भाष्यपङ्क्तयः उपयोगाय कल्पिष्यन्ते। तर्हि भाष्ये उक्तं कथिते अभिहिते त्वविधिः त्वमतिः गुणकर्मणि लादिविधिः सपरे। किं तात्पर्यं? कथिते लादिभिः अभिहिते त्वविधिः एष भवति। त्वविधिः, त्वविधिः इत्युक्ते तव विधिः, त्वविधिः। तवविधिः इत्युक्ते अन्यविधिः, अन्यस्य विधिः इत्युक्ते अन्यस्य मते विधिः। तर्हि किमिदं तव विधिः, त्वविधिः, त्वमतिः। तस्य अर्थः कृतः त्वमतिः। त्वमतिः इत्यस्य अर्थः अन्यस्य मतिः, अन्यस्य सिद्धान्तः। किमिदं त्वमतिरिति? तव मतिः त्वमतिः। तर्हि एतान् विहाय अन्येषाम् इत्युक्ते यः सिद्धान्तः एषः येषाम् अन्येषां वर्तते तान् विहाय तदपेक्षया अन्येषां कः सिद्धान्तः? तर्हि गुणकर्मणि लादिविधिः सपरे। सः परेण योगेन गुणकर्मणि लकाराः विधीयन्ते। तर्हि तत्र उक्तम् अग्रे यत् अनल्पमतेः वचनं स्मरत। अनल्पमतिना आचार्येण अस्मिन् विषये किमपि उक्तं तत् स्मरत। ध्रुवचेष्टितयुक्तिषु चाप्यगुणे तदनल्पमतेर्वचनं स्मरत। ध्रुवयुक्तिषु चेष्टितयुक्तिषु च अपि अगुणे कर्मणि लादयो भवन्ति। इत्युक्ते ध्रुवयुक्तिषु इत्युक्ते अकर्मकेषु अस्माभिः गतिबुद्धिप्रत्यवसानार्थ शब्दकर्म कर्मकाणाम् अणिकर्ता शरणौ। पुनः मासम् आस्ते, मासम् आस्यति देवदत्तम् इत्यादयः प्रयोगाः सन्ति। तर्हि ध्रुवयुक्तिषु अपि च चेष्टितयुक्तिषु, चेष्टितयुक्तिषु इत्युक्ते कत्यर्थादिषु अगुणे कर्मणि लकाराः विधीयन्ते। इत्युक्ते लकारः कस्मिन् अर्थे भवति? ध्रुवयुक्तिषु चेष्टितयुक्तिषु अगुणे कर्मणि लादयो भवन्ति। तर्हि वचनं किं तस्य? तर्हि प्रधानकर्मणि आख्येये लादीन् आहूद्यकर्मणाम् अप्रधाने दुहादीनाम्। तर्हि दुहादीनां यदा लकारः क्रियते तर्हि अप्रधाने कर्मणि भवति ण्यन्ते कर्तुश्च कर्मणः। एतत् सर्वं तत्र एकस्यां कारिकायाम् अग्रे सङ्गृहीतं वर्तते। गौडे कर्मणि दुह्यादे प्रधाने निरीकृष्वहां बुद्धिभक्षार्थयोः शब्दकर्मणां च निजेच्छया प्रयोज्य कर्मणि अन्येषां ण्यन्तानां लादयो मताः ह्रिक्रोर निजेच्छया किं वा प्रयोज्ये बहुदर्शिभिः लक्ष्यं दृष्ट्वा निर्णयोऽत्र कर्तव्यो भाष्यपारगैः इति उद्योते नागेशभट्टेन उक्तम्। अत्रापि बहुविचारणीयं वर्तते। किं यद् अस्माभिः उच्यते यद् गौडे कर्मणि दुह्यादेः तदेव भाषादृष्ट्या अंगीकरणीयम् अथवा अन्येषां केषाञ्चित् मते अन्यदपि सम्भवति। तस्य उल्लेखः भाष्यकारेण कृतः वर्तते। अपि च
किं गौणं कर्म किं च प्रधानं कर्म इति शास्त्रदृष्ट्या एकं, किंच अस्माकम् अनुभवदृष्ट्या वक्तुः कदा किं गौणत्वेन विवक्षितं किं प्रधानत्वेन विवक्षितम् एतत् सर्वमपि पुनर्विचारणीयं भविष्यति। अतः एतद् भाष्यं सर्वथा अत्र भाष्ये यानि विविधानि मतानि उपस्थापितानि सर्वाणि मतानि भिन्न भिन्न परिस्थितौ संघटन्ति इति अहम् अनन्तरं विचारयिष्यामि। अतः इदानीं यावत् अयं विषयः समागतः यत् लकारः यदा द्विकर्मक धातुभ्यः भवति तदा लकारः किं गौडे कर्मणि भवति वा अथवा प्रधाने कर्मणि। तर्हि एकं मतं दत्तं प्रधाने कर्मणि, अनल्पमतेः वचनं दत्तम् इत्युक्ते दुहादीनाम् अप्रधाने कर्मणि। तद् अयमस्ति सिद्धान्तः, अयं च पूर्वपक्षः इत्यादिकम् अस्माभिः प्रतिपाद्यते वैयाकरणैः। अत्र यः पक्षः वर्तते सः पूर्वपक्षः, सः प्रत्याख्येयः, अयं च सिद्धान्तपक्षः। किञ्च कदाचित् अस्माभिः एतादृशो सन्दर्भे भाषादृष्ट्या एतदपि विचारणीयं भवति यत् संस्कृतं तावत्, संस्कृतस्य प्रयोगः तावत् बहु व्यापकः वर्तते। एकेन वाक्येन कः अर्थः, कस्य वक्तुः अभिप्रेतः कः अर्थः वर्तते तत्र विवक्षा भिन्ना भवितुमर्हति। गौडे प्राधान्येपि भेदः भवितुमर्हति, लकारेपि भेदः भवितुमर्हति। इदानीम् एतद् मया यदुच्यते तद् भवन्तः अशास्त्रीयम् इति चिन्तयेयुः, किञ्च अहं निवेदये न तु कमपि सिद्धान्तम् अहम् इदानीं न प्रस्तौमि, केवलम् एतद् वदामि, एतत् सर्वं भाष्यसन्दर्भम् अस्माभिः भाषादृष्ट्या पुनर्विचारणीयं भविष्यति। कदाचित् एतेनैव क्रमेण अहं तत्रापि गमिष्यामि। इदानीं तु केवलं शास्त्रीयं पक्षं प्रस्तोतुं भाष्यं मया उपस्थाप्यते। तर्हि एतावत्पर्यन्तम् आगतं प्रथमं भाष्यकारेण एका कारिका दत्ता, तत्र कतिचन धातवः पठिताः, पुनः तत्र केषाञ्चित् धातूनां प्रत्याख्यानं कृतं, त्रयाणामेव ग्रहणं कृतं, पुनश्च तत्र कश्चन प्रसङ्गः आनीतः यत्र लकारः कस्मिन् अर्थे भवति, यत्र उभयं कर्म भवति तत्र लकारः किं कर्म अभिधत्ते, गौणं वा प्रधानं वा। तर्हि एतावत्पर्यन्तं भाष्यं दृष्ट्वा कः निष्कर्षः प्राप्तुं शक्यते अस्माभिः। यद् अपादान पूर्विका प्राप्तिः वर्तते वा याच धातोः, अथवा सः सम्पूर्णोऽपि पूर्वपक्षः। अत्र उक्तं भवन्तः पश्यन्तु, अकारकं हि अकथितात्। तर्हि अकथितात् पूर्वमुक्तं खलु, कथिते लाद्यश्चेत् स्युः षष्ठीं कुर्यात् तदा गुणे। तर्हि गुणे षष्ठी कथं भवेत्, तत्र अकारकं हि अकथितात्। एतद् भाष्यं स्वीकृत्य मनसि किम् आगच्छति, यद् यदि अकथितं तावत् अकारकं भवति इत्युक्तेन शेषत्वेन विवक्षितं भवति इति एकः सिद्धान्तः मनसि आगच्छति। कदाचित् अमुं पक्षम् आश्रित्य भट्टोजीदीक्षितेन अकथितकारकाणां शेषत्वेन विवक्षा दर्शिता, शाब्दबोधेऽपि तथैव व्याख्यानं प्रस्तुतं। पुनश्च पूर्वं यदुक्तं न हि याचनादेव अपायो भवति, त्रीणि एव उदाहरणानि, तं भाष्यम् आश्रित्य नागेशभट्टः
यास धातोः प्रयोगे, पृच्छ धातोः प्रयोगे, भिक्ष धातोः प्रयोगे, तेषां प्रयोगे अपादानकारकस्य विवक्षां प्रतिपादयितुं न शक्नुमः इति प्रतिपादयति। किंच तद्भाष्यं किं सर्वथा स्वीक्रियते चेत् न स्वीक्रियते चेत् तर्हि भाष्यस्य पौर्वापर्यं दृष्ट्वा भाष्यकारस्य कः निष्कर्षः? तर्हि वस्तुतः एतत् सूत्रम् एव पर्याप्तं भाष्यकारस्य निष्कर्षं ज्ञातुं नास्ति। इतोपि अन्यानि सूत्राणि आकडारादिका संज्ञा इत्यादीनि वर्तन्ते। यत्र यः प्रसङ्गः आगतः तद्दृष्ट्वा भाष्यकारस्य यत् तात्पर्यं भट्टोजीदीक्षितेन स्वीकृतं तद् अस्माभिः विचारयिष्यते। पुनः नागेशभट्टेन यत् भाष्यकारस्य अभिप्रायः स्वीकृतः तदपि विचारयिष्यते। पुनश्च अत्र कारिकायां के धातवः भाष्यकारेण परिगणिताः, तान् विहाय के धातवः मध्ये मध्ये अन्यैः आचार्यैः स्वीकृताः, पुनश्च तेषां खण्डनमण्डनं विहाय सिद्धान्तरूपेण भट्टोजीदीक्षितेन या कारिका प्रस्तुता तत्रापि नागेशभट्टस्य या विमितिः सापि अस्माभिः परीक्षणीया विचारणीया वर्तते। तर्हि अहं मन्ये अद्यतनं यद् मया व्याख्यायते तत् केवलम् अस्य सूत्रस्य केवलं भट्टोजीदीक्षितेन कः अभिप्रायः स्वीकृतः सिद्धान्तकौमुद्यां किं व्याख्यानं प्रदत्तं, पुनश्च अत्र मतभेदकारणस्य भूतं यद् भाष्यं वर्तते भाष्ये च परस्परं पूर्वापर प्रसङ्गं दृष्ट्वा मतभेदानां स्थितिः भवति। अयं विषयः केवलम् अनुमातुं शक्यते। किंच भाष्यं विना तद्व्याख्यानं पूर्णं न भवति, तस्य तेषां कथनस्य तात्पर्यमपि पूर्णं न भवति। अस्तु, इदानीम् अहम् एतत् सर्वं विहाय किञ्चित् अस्मिन् विषये अद्यतनव्याख्यानस्य निष्कर्षं वदामि। यतोहि अद्य भवन्तः किञ्चित् निष्कर्षं प्राप्नुयुः, अन्यव्याख्याननिष्कर्षं प्राप्नुयुः इति तु न भवति खलु। तर्हि अद्यापि कञ्चन निष्कर्षं प्राप्य पुनः अग्रिमव्याख्यानस्य प्रतीक्षां कुर्युः। तर्हि अग्रे शास्त्रदृष्ट्या समीक्षा विधास्यते। इदानीम् अद्य मया भाषादृष्ट्या केचन विषयाः वक्तव्याः। तत्र शास्त्रं च मूले अस्माभिः स्वीक्रियते। इदानीं शास्त्रं विस्मरामः एकत्र, भाष्यपङ्क्तिं च विस्मरामः। इदानीं लौकिकं केवलम् उदाहरणं पश्यामः। तर्हि एतादृशी स्थितिः भाषायां गाय को दूधता है हिंदी भाषया तो न उच्यते। संस्कृते सामर्थ्यं वर्तते, वक्तुं शक्यते। अतः सर्वं सामर्थ्यं सर्वत्र भाषायां भवेत् इति नास्ति, संस्कृते वर्तते। पश्यन्तु, इदानीम् अहं शास्त्रं विहाय किञ्चित् उक्त्वा अनन्तरं पुनः शास्त्रचर्चायां प्रसङ्गे सर्वं स्मारयिष्यामि। इदानीम् अहं तस्मिन् प्रसङ्गे एव किञ्चित् आचार्याणां विनीतचैतन्यमहोदयानां स्मरणं कर्तुम् इच्छामि। ते अस्माकं पूज्याः सन्ति। IIIT हैदराबाद् मध्ये ते सङ्गणकभाषाविज्ञानविशेषज्ञाः, भारतीयविद्याविशेषज्ञाः। आधुनिकयुगे ते ऋषिकल्पाः आचार्याः सन्ति। तेषां यत् चिन्तनम् अस्यां दिशि वर्तते तदपि किञ्चित् मया यद् अनुभूतं तदपि किञ्चित् प्रस्तुतुम् इच्छामि। ते वदन्ति, हिंदी में उनकी बात को मैं रखूं आपके सामने तो अच्छा रहेगा थोड़ा सा। यद हाँ, गाय को दूहना जहां ईप्सित है, ईप्सितम है, गाय को दूहता है, दूध जो है वह उसका ईप्सितम जब नहीं होता। ये उदाहरण सार्वत्रिक नहीं होते। एतादृशानि उदाहरणानि
भिन्नस्थितौ भवन्ति। यत्र उभयं सम्भवति तत्र अस्माभिः किं विवक्षणीयं। तो विवक्षायाः अपि कश्चन हेतुः भवति खलु, मनसि काचित् भावना भवति खलु, काचित् स्थितिः भवति। तर्हि गाय से दूध दूहता है, ठीक है, गोः पयः दोग्धि। गाय का दूध दूहता है, ठीक है, गोः पयः दोग्धि। किंच गौः यदा नवप्रसूता इदानीं दुग्धे तस्य मतिः नास्ति। तस्य मतिः वर्तते गाय को दूह दो, दूध निकाल दो, गाय स्वस्थ रहे। तस्य ईप्सितमं गौः वर्तते। तर्हि एतादृशानि उदाहरणानि अत्र वस्तुतः तैः इदानीं मया किं साधु किम् असाधु तेषां कथनं साधु वा असाधु वा इति किमपि नोच्यते। उदाहरणविषये तेषां यद्वचनं तदहं केवलं प्रस्तौमि, अनन्तरं तत्रापि समीक्षां विधास्यामि। किञ्चित् भवति लौकिकव्यवहारदृष्ट्या, भाषाप्रयोगदृष्ट्या, पुनः शास्त्रपरम्परादृष्ट्या, पुनः शास्त्रस्य पौर्वापर्यदृष्ट्या सर्वमेतत् विचार्य अस्माभिः कश्चन शास्त्रीयः निष्कर्षः प्राप्तव्यः भवति। तर्हि तेषां कथनं वर्तते, गां दोग्धिपयः इत्यत्र वस्तुतः इदानीं केन कर्मसंज्ञा इति ते न वदन्ति। ये आप जानिए, व्याकरण के लोग कैसे आपको करना है, कथितं च करना है, कर्तुसित्वं लगाना है, वो उसमें पचड़े में नहीं पड़ते। तेषां कथनम् इदं वाक्यं गां दोग्धिपयः इति वाक्यं तावत् तदा प्रयुज्यते यदा गौः कर्मत्वेन अभीष्टा अस्ति, दुग्धमपि यद्यपि अभीष्टं वा किञ्चित् अनीप्सितं वा भवितुमर्हति। तर्हि तेषां कथनानुसारं किं भवितुमर्हति, सूत्रस्य पौर्वापर्यं वा सूत्रस्य औचित्यं वा एतद् भिन्नम्। उदाहरणं पश्यामः, अनन्तरं सूत्रस्य सङ्गतिं पश्यामः। तर्हि तेषां कथनानुसारं किम् आगतं, यद् गौः एव यदा गोपालेन ईप्सितमरूपेण अभीष्टा वर्तते, तर्हि सः इच्छति गाय से दूध को अलग कर दो और गाय जो है वह स्वस्थ रहे, गाय ठीक रहे। तो गाय को दूहना अभीष्ट, उसको गाय को दूहना, वहाँ दूह का क्या अर्थ करेंगे, एक विचारणीय पक्ष है। तो गाय को दूहना उसको अभीष्ट है, तो वह ईप्सित प्रधान कर्म, वो कह रहे हैं वो प्रधान कर्म है। गाय का दूध है वो तो अब प्रधान हो गया कहिए, लेकिन गाय प्रधान हो गई। किस सूत्र से हुआ ये विषय अलग हो गया, मैं केवल आपका ध्यान दिला रहा हूँ कि ये दृष्टि भी एक है। इन उदाहरणों में एतादृशेषु सर्वेषु उदाहरणेषु तेषां कथनं वर्तते यत् याच इत्यत्रापि बलिं याचते वसुधाम्। तर्हि बलिम् इत्यत्र कदा प्रयोगः भवति, सः वामनः तस्य वस्तुतः ईप्सितमं याचनक्रियायाः ईप्सितमं बलिरेव वर्तते, वसुधा नास्ति। सः वसुधां याचितुं बलिं न आगतः, अपितु बलिरेव तस्य अभीप्सितं वर्तते। अतः प्रयोगं दृष्ट्वा ते वदन्ति बलिरेव अत्र वस्तुतः ईप्सितमं वर्तते। तर्हि एतादृशवाक्यानि तत्र प्रयुज्यन्ते। अनन्तरं यदा वाक्यं प्रसिद्धं भवति, अनन्तरं सामान्यरूपेण सर्वे जनाः तथा व्यवहारं कुर्वन्ति। किञ्च मूलतः एतादृशानां वाक्यानां यः अभिप्रायः कस्याञ्चित् विशेषस्थितौ आसीत्, तत्र कथा भिन्ना, तस्यैव अनुकरणं जनाः कुर्वन्ति। अनन्तरं तस्य अभिप्रायं विनापि कुर्वन्ति कदाचित्, सा भिन्ना कथा। तर्हि एवमेव पृच्छ धातोः प्रयोगे पश्यन्तु। तर्हि प्रयोगः, इदानीं सूत्रं त्यजन्तु। इदानीं सूत्रम् अहम् इदानीं स्वीकरोमि चेत् भवन्तः प्रक्ष्यन्ति शास्त्रज्ञाः, भैया किससे करेंगे आप, वो ईप्सितम है तो अकथितम की क्या आवश्यकता है। मैं बोल रहा हूँ सूत्र को एक तरफ रखिए, शास्त्र को एक तरफ रखिए, और ऐसे आचार्यों के जो विचार हैं उनको भी हम सूत्र से अलग हट करके भाषा की दृष्टि से विचार करें। अयं प्रसंगः वर्तते, अतः एतादृशः विचारः अस्माभिः करणीयः। तर्हि यतोहि मया किमर्थम् अद्य मया प्रथमम् उक्तं
संस्कृतसप्ताहोत्सवः अयं प्रवर्तते संस्कृतभाषायाः कृते किञ्चित् भाषादृष्ट्यापि शास्त्रमुखेन शास्त्रमाध्यमेन किञ्चित् अस्माभिः विचारणीयम् एतत् अशास्त्रीयं न भवति एतत् अत्रापि किञ्चित् भाष्यं प्रमाणं सूत्रं प्रमाणम् एतत् सर्वं वक्ष्यते अनन्तरं केवलम् इदानीम् अहं सर्वेषां मतानि एव प्रस्तुतवान् अस्मि किञ्चित् भवन्तः जानीयुः तर्हि इदानीमपि नूतनं किञ्चित् चिन्त्यते ते वदन्ति पृच्छ धातोः प्रयोगे शिष्यं श्लोकं पृच्छति अत्र तस्य अभिप्रेतं किं वर्तते सः शिष्यं परीक्षते शिष्य से श्लोक पूछता है ये अलग बात हुई शिष्य को पूछता है श्लोक ये अलग बात हुई कोई रास्ता में जा रहा है रास्ते में रास्ता भटक गया किसी से पूछा तो माणवक से रास्ता पूछता है माणवक से पूछता है रास्ता उसको रास्ता जो है वो मुख्य रूप से ज्ञातव्य है तो वो एक पक्ष हुआ लेकिन उनका कहना है ये पृच्छ का जो उदाहरण है वह परीक्षा की दृष्टि से होता है कि वहाँ शिष्य को पूछता है शिष्य से विषय ज्ञान करना है या रास्ता पूछना ये चीज़ तो अपादान से ठीक है लेकिन द्वितीया का प्रयोग जो होता है वह शिष्य को परीक्षा की दृष्टि से देखता है वो उसके प्रश्न का जो उसके पूछने का जो ईप्सित है वो शिष्य को आता है कि नहीं तो शिष्यम पृच्छति शिष्यम परीक्षते वो उनका तात्पर्य है इसमें मैं कोई कमेंट नहीं कर रहा हूँ कि वो तात्पर्य उनका ठीक है या नहीं है इसमें हम अलग से शास्त्र दृष्टि से विचार करेंगे किंच अत्र यानी बहुविधानि मतानि सन्ति तानि मया प्रस्तूयन्ते पुस्तकेषु यानि मतानि सन्ति तानि किञ्चित् दिङ्मात्रं मया दर्शितानि किञ्चिदानीं यानि मतानि विचारणायाम् आधुनिकविद्वत्सु वर्तन्ते तानि मतान्यपि अस्माभिः ज्ञातव्यानि सन्ति तर्हि अयं धातुः अयं प्रयोगः एतादृशः प्रयोगः विशेषस्थितौ भवति अतः एतस्य आरम्भः प्रयोगस्य एतादृशप्रयोगाणां कृते जातः किञ्च प्रयोक्तारः तम अभिप्रायं त्यक्त्वापि प्रयोगं कुर्वन्ति अतः शास्त्रकाराणां पुनः यत्नः प्रवर्तते कश्चन इदानीं यस्य अभिप्रायः तथा नास्ति चेत् तर्हि प्रयोगास्तु सन्ति तर्हि वैयाकरणैः साधुत्वं सम्पादनीयं कथं साधुत्वं सम्पाद्यते इत्यादयः भिन्नाः विषयाः बहुविधाः विषयाः तर्हि किं मूले एतादृशी भावना आसीद् वा अथवा कश्चन ऐतिहासिकः क्रमः उदाहरणस्य तादृशः लभ्यते वा अस्ति वा इत्यादिकं सर्वम् अस्माभिः विचारणीयं भवतु नाम इदानीम् अस्माभिः किम् उक्तं यद् भट्टोजीदीक्षितेन उक्तं यद् एतत् सूत्रं वस्तुतः कर्मणः शेषत्वेन विवक्षायां प्रवर्तते षष्ठी न स्यात् इत्युक्ते एतत् सूत्रं विनापि द्वितीया भवितुं कर्मसंज्ञा भवितुम् अर्हति गवादीनां तस्य तेषां तात्पर्यं तत्र भाष्ये तथा प्रसंगाः अपि सन्ति तर्हि अत्र अस्य सूत्रस्य पुनश्च पूर्वतनसूत्रद्वयस्य विषयविभागः अतीव सुस्पष्टः नास्तीति प्रतिपादयति एस.टी. जोशी महोदयः तर्हि सः वदति बैटरी थोड़ी डिस्चार्ज हो रही है इसको लगाइए एक्सटेंशन लगाइए सः वदति यद् वस्तुतः एतादृशं व्याख्यानं यद् अस्माभिः क्रियते तद् वस्तुतः पाणिनेः अभिप्रेतं नास्ति सः वदति यद् अत्र अकथितशब्दस्य अर्थः वस्तुतः यह श्रूयते शब्दः सैव अर्थः नहीं कहा गया इसका मतलब वाक्य में जब कर्म नहीं भी कहा जाता तब भी अकथित कर्म को लेकर के भी वाक्य में यदि कोई
सकर्मकता की बात हो या कर्म की अपेक्षा की बात हो, जैसे कर्मणा यम हि प्रैति ससंप्रदानम, तरी विप्राय ददाति, गाम नहीं कहा, विप्राय ददाति। तो विप्राय ददाति में बिना कर्म के प्रयोग के भी कर्मणा यम अभिप्रैति कैसी व्याख्या करेंगे? तर्हि एतादृश स्थले अकथितमपि कर्म भवति इति सः व्याचष्टे। तर्हि इदानीं यावत् अस्माभिः या विचारणा क्रियमाणा अस्ति तां सर्वामपि सः, एवं नास्ति सः आचार्यः शास्त्रं सम्यक् न जानाति अथवा सः अज्ञात्वा व्याख्यानं करोति, वयमेव केवलं शास्त्रं पठामः जानीमः इत्यपि नास्ति। तेन आङ्ग्लभाषया महाभाष्यस्य व्याख्यानं कृतं वर्तते, तेन अष्टाध्याय्याः अपि आङ्ग्लभाषया व्याख्यानं कृतं वर्तते। तर्हि शास्त्रकारस्य, महाभाष्यकारस्य, टीकानां पुनश्च या परंपरा व्याकरणशास्त्रस्य वर्तते तां सर्वामपि परंपरां पठित्वा दृष्ट्वा विचार्य तेन एतादृशं मतम् उपस्थापितम्। यद् अकथितशब्दस्य अस्माभिः यः अर्थः कृतः सः सर्वोऽपि अर्थः पाणिनिना अभिप्रेतः अर्थः न। तर्हि अस्माभिः किं स्वीक्रियते? अस्माभिः स्वीक्रियते यथोत्तरं मुनीनां प्रामाण्यं। तर्हि भाष्यस्यापि तद्दृष्ट्या तेन अत्र प्रामाण्यं न स्वीक्रियते, इत्युक्ते सः केवलं पाणिनेः प्रामाण्यम् अङ्गीकरोति। तर्हि भाष्यस्य प्रामाण्यं नाङ्गीकरोति इति नास्ति। अत्र अस्माभिः विचारणीयं यद् वस्तुतः भाष्यं किं भाष्यं सूत्रकारैः यत् सर्वथा निष्कृष्टम् अभिप्रेतं तदेव झटिति प्रस्तौति, अथवा सः अपि सूत्रकारस्य कः अर्थः अभिप्रेतः अत्र यतते। मन्ये भाष्यं न भविष्यत् चेत् पाणिनीयं व्याकरणं सुरक्षितं न भविष्यत्। भाष्यकारः जातः, अतः इदानीं पाणिनिः जीवति, अत्र कस्यापि विमतिः नास्ति। किञ्च यथोत्तरं मुनीनां प्रामाण्यम् इत्यत्रापि विमतिः नास्ति। यद् अस्माभिः सूत्रं ज्ञातव्यं चेत् भाष्यकारस्य प्रामाण्यम् अङ्गीकृत्यैव सूत्रस्य अर्थः अस्माभिः प्रथमदृष्ट्या कर्तुं शक्यते। यतोहि वयं तथा बुद्धिमन्तः न, किञ्च भाष्यं दृष्ट्वा एवं अनुमातुं शक्यते अस्माभिः यत् भाष्यकारोऽपि सूत्रस्य अर्थकरणे यतमानः दृश्यते, सोऽपि प्रयतमानः दृश्यते यत् कदाचित् सूत्रस्य अयमर्थः, सूत्रकारेण अयमर्थः अभिप्रेतः स्यात्, अयमर्थः अभिप्रेतः स्यात्, अयमर्थः अभिप्रेतः स्यात्। तर्हि संस्कृतसप्ताहस्य उत्सवस्य मध्ये मम एतत् निवेदनं वर्तते यत् अस्माकं शास्त्राणां चिन्तनम् अवरुद्धं नास्ति, सर्वं निष्कृष्टम् अस्ति, इदानीम् इतोपि अनुसन्धेयं नास्ति इत्यपि नास्ति। वस्तुतः अस्माकं या ज्ञानपरम्परा इदानीं किञ्चित् अस्माभिः ज्ञातव्यं, सा मध्ये मध्ये बहु व्यवहिता। किञ्चित् इतोपि व्याकरणशास्त्रेण सह कश्चन प्रासङ्गिकः विषयः आगतः, सोऽपि मया वक्तव्यः। अस्माकं यः इतिहासः वर्तते सः अतीव प्राचीनः। कदा पाणिनेः अष्टाध्यायी रचिता पाणिनिना
तदपि पुनर्विचारणीयं। तर्हि इतिहासेपि अस्माभिः यद् ज्ञायते तन्नास्ति, तत्तु वस्तुतः आरोपितमिव दृश्यते। किंच युक्तियुक्त्या अस्माभिः अस्माकम् इतिहासदृष्ट्या यदि समीक्षा क्रियते चेत् एवं ज्ञास्यते यत् यावान् कालभेदः अस्माभिः इदानीन्तन पाश्चात्यैः स्थापितेन इतिहासेन ज्ञायते, ततोपि अधिकः कालभेदः अस्ति, कालव्यवायः वर्तते। तर्हि पाणिनेः कालात् परं पतञ्जलेः काले यः पक्षः, यः सिद्धान्तः अधुनातनैः स्थापितः, यत् पाणिनेः कालः ईस्व्याः पूर्वं 6 शताब्दी वर्तते अथवा 5 शताब्दी, 5म शताब्दी वर्तते इत्यादिकमेव प्रमाणीभूतं नास्ति। वस्तुतः गौतमबुद्धस्य कः कालः, पाणिनेः कः कालः, एतत् सर्वं पुनर्विचारणीयम्। इदानीं प्रसङ्गः कः वर्तते, मम कथनस्य प्रसङ्गः वर्तते यावान् कालः अस्माभिः अधुनातनैः विद्वद्भिः बोधितः अस्माभिः ज्ञायते, ततोपि प्राचीनः कालः वर्तते एतासां रचनानां। तर्हि मध्ये मध्ये महान् व्यवायः सञ्जातः। तर्हि किं जातं? कालव्यवायेन अस्माकं शास्त्रपरम्परायां मध्ये मध्ये लोपाः अपि अभूवन्। पुनः कश्चन अग्रिमः आचार्यः तानि व्याख्यातुं प्रावर्तत। अतः अस्माकं काचित् प्राचीनग्रन्थानां लुप्ता परम्परा वर्तते व्याख्यानस्य। अस्यां स्थितौ लुप्तायाः परम्परायाः एव पुनः स्थापनार्थं वार्तिककारः, भाष्यकारः अपि यतमानः वर्तते। अतः इदानीम् अस्माभिः एतद् न मन्तव्यं यद् भाष्ये सर्वं सुव्यवस्थितरूपेण इतोपि अधिकं चिन्तयितुं यत् अशक्यं वर्तते, अतः तद् स्थापितम्, अतः इदानीम् अस्माभिः किमपि अत्र चिन्तनीयं नास्ति। यः कोऽपि आचार्यः अत्र किमपि अन्यत् वदति, अहं वदामि यत् कोऽपि आचार्यः एतत् सर्वम् अविचार्य वदति चेत् अवश्यं निराकरणीयं। किञ्च यः कोऽपि आचार्यः अत्र सर्वं ज्ञात्वा अपि च सकारात्मकबुद्ध्या वदति, तर्हि अस्माभिः विचारणीयं, तत् सोऽपि पक्षः ज्ञातव्यः। तर्हि मया अद्य यद् वक्तुम् इष्टं तद् आसीत् केवलम् अकथितं च सूत्रस्य विचारविषयाः के सन्ति। प्राथमिकछात्राणां कृते तु मया किञ्चिदुक्तम्, अन्येषां विद्यार्थिनां कृते ये विचाराः, विचारस्य यः महान् क्रमः वर्तते, परंपरा विशेषः वर्तते, तत्र भूमिका मया उक्ता। भाष्यवचनम् उक्त्वा मया भूमिका उक्ता। मन्ये अत्र भाष्ये यद् मूलम् उक्तं तस्य व्याख्यानं टीकाकर्तृभिः तत्र प्रदीपकारेण, पुनश्च शब्दकौस्तुभे, पुनश्च उद्योते या व्याख्यानपरम्परा सा अस्माभिः करणीया। पुनश्च तत्रैव ये विषयाः आगताः तेषामेव अग्रिमेषु ग्रन्थेषु एतेषाम् आचार्याणां ग्रन्थाः सन्ति, तत्र विचारणा अस्माभिः विधास्यते। काशिकाकाराणामपि मतं विचारयिष्यते। माधवीयथाद्वृत्तौ परिगणनविषये कश्चन विचारः वर्तते, सोऽपि अस्माभिः कथयिष्यते। तर्हि अद्य मन्ये अकथितञ्च इति सूत्रस्य मया आगामी विचारणायां ये विषयाः विचारयिष्यन्ते तस्य भूमिका प्रस्तुता वर्तते। अपि च प्राथमिकः कश्चन विषयः मया प्रस्तुतः वर्तते। मन्ये एतावत् एव उक्त्वा अहं विरमामि चेत् वरं भवति। कः कालः इदानीं जायमानः वर्तते, तर्हि मध्ये व्यवायः आगतः, अतः इदानीं 2 जायमानं वर्तते। इदानीम् अहं विरमामि। सर्वेभ्यः नमस्काराः। मम तात्पर्यं यद्वर्तते तत्र
शास्त्रस्य मूलं दृष्ट्वा भाष्यस्य मूलं दृष्ट्वा भाष्यकाराणां यः सिद्धान्तः तं सिद्धान्तं ज्ञात्वा परवर्तिनाम् आचार्याणां मतं ज्ञातव्यं। पुनश्च एतत् सर्वं ज्ञात्वा पठित्वा वा ये नूतनविचारकाः, नूतन इत्युक्ते अस्माकम् अपेक्षया नूतनाः न सन्ति, ते तु महान्तः ज्येष्ठाः आचार्याः, यथा मया उक्तम् एस्.टी. जोशी महोदयः वा विनीत चैतन्य महोदयः वा, तेषामपि काचित् दृष्टिः अत्र वर्तते। तेषां मतानि अस्माभिः ज्ञातव्यानि प्रथमम्, अनन्तरं यदि निराकरणीयानि चेत् तानि निराकरणीयानि, यदि तत्र गुणाः सन्ति चेत् तानि मतानि स्वीकरणीयानि। अतः महती संभावना अस्माकम् अध्ययनस्य, अनुसन्धानस्य प्रतिसूत्रं, प्रतिशास्त्रं, प्रतिपङ्क्ति विद्यते। अतः सर्वं यत् अस्माभिः ज्ञायते तत्सर्वं पुनः पुनः अस्माभिः आलोकनीयं, पठनीयं, विचारणीयम्। अस्मिन्नेव क्रमे भवन्तः सर्वेपि समुपस्थिताः। अहं मन्ये भवतां सर्वेषाम् एकवारं पुनः संस्कृतसप्ताहस्य अवसरे स्वागतम्, अभिनन्दनं विना अयं कार्यक्रमः पूर्णः न भवति, अद्यतनं व्याख्यानं पूर्णं न भवति। अतः एकवारं सर्वेषां कृते मम शुभाशयाः सन्ति, शुभकामनाः सन्ति। अपि च मया किञ्चित् शास्त्रव्याख्यानेन सह भाषायाः दृष्ट्यापि अपि च अधुनातनचिन्तनदृष्ट्यापि काचित् भूमिकाया प्रस्तुता। तत्र हेतुः अयमेव वर्तते यत् संस्कृतसप्ताहस्य अवसरे अस्माभिः काचित् नूतना दृष्टिरपि प्रस्तोतव्या भवति। अस्माकं यानि मित्राणि सन्ति, छात्रमित्राणि सन्ति, अस्माकं छात्रसुहृदः ये सन्ति, ते अस्यां दिशि विचारणां करिष्यन्ति। अपि च मन्ये अग्रे अयमेव विषयः, अकथितं चेति विषयः एव अस्माभिः स्वीक्रियते। अमुं विषयम् आश्रित्य व्याख्यानद्वयं वा त्रयं वा चतुष्टयं वा भविष्यति। अद्य तु भूमिकामात्रं मया प्रस्तुतं। मन्ये सर्वेभ्यः श्रोतृभ्यः, दर्शकेभ्यः नमस्काराः। अस्य सङ्घटनस्य यः संस्कृतशौर्यमिति भवतां वर्गः वर्तते, तस्य ये आयोजकाः, विशेषरूपेण राजकुमार महोदयः, अन्ये च ये तस्य सहायकाः, अपि च अत्र ये सम्बद्धाः, तेषां सर्वेषाम् अहम् अभिनन्दनं व्याहरामि। संस्कृतसप्ताहस्य शुभकामनाः प्रयच्छामि। अपि च सर्वेपि ये सन्ति अस्माकं मित्राणि, सुहृदः, छात्राः, तेषाम् अपि अभिनन्दनं व्याहरामि। विदुषां कृते प्रणतिं निवेदयामि। धन्यवादाः, नमस्काराः।